अथ श्री परशुराम सहस्रनाम स्तोत्रम्। ओं रामः श्रीमान् महाविष्णुर्भार्गवो जमदग्निजः तत्त्वरूपी परं ब्रह्म शाश्वतः सर्वशक्तिधृक् वरेण्यो वरदः सर्वसिद्धिदः कञ्जलोचनः राजेन्द्रश्च सदाचारो जामदग्न्यः परात्परः परमार्थैकनिरतो जितामित्रो जनार्दनः ऋषिप्रवरबन्धश्च दान्तः शत्रुविनाशनः सर्वकर्मा पवित्रश्च अदीनो दीनसाधकः अभिवाद्यो महाभीरस्तपस्वी नियमः प्रियः स्वयंभूः सर्वरूपश्च सर्वात्मा सर्वदृक्प्रभुः ईशानः सर्वदेवादिर्वरीयान् सर्वगोच्युतः सर्वज्ञः सर्ववेदादिः शरण्यः परमेश्वरः ज्ञानभाव्यो परिच्छेद्यः शुचिर्वाग्मी प्रतापवान् जितक्रोधो गुडाकेशो द्यतुर्मानरिमर्दनः रेणुकातनयः साक्षादजितोऽव्यय एव च विपुलांशो महोरस्कोतीन्द्रो वन्द्यो दयानिधिः अनादिर्भगवान्निन्द्रः सर्वलोकारिमर्दनः सत्यः सत्यव्रतः सत्यसन्धः परमधार्मिकः लोकात्मा लोककृल्लोकवन्द्यः सर्वमयोनिधिः वस्योदयासुधीर्गोप्ता दक्षः सर्वैकपावनः ब्रह्मण्यो ब्रह्मचारी च ब्रह्मप्रकाशकः सुन्दरो जिनवासश्च ब्रह्मसूत्रधरः समः सौम्यो महर्षिः शान्तश्च मौञ्जी भृद्दण्डधारकः कोदण्डी सर्वजिच्छत्रदर्पः पुण्यवर्धनः कविर्ब्रह्मर्षिवर्धः कमण्डलुधरः कृति महोदारो तुलोभाव्यो जितषड्वर्गमण्डलः कान्तः पुण्यः सुकीर्तिश्च द्विभुजश्चादिपूरुषः अकल्मषो दुराराध्यः सर्वावासः कृतागमः वीर्यवान् स्मितभासी च निवृत्तात्मा पुनर्वसुः अध्यात्मयोगकुशलः सर्वायुधविशारदः यज्ञस्वरूपे यज्ञेशो यज्ञपालः सनातनः घनश्यामः स्मृतिः शूरो जरामरणवर्जितः धीरोदान्तः स्वरूपश्च सर्वतीर्थमयो विधिः वर्णी वर्णाश्रमगुरुः सर्वजित्पुरुषोऽव्ययः शिवशिक्षापरो युक्तः परमात्मा परायणः प्रमाणरूपो दुर्गेयः पूर्णः क्रूरः क्रतुर्विभुः आनन्दोऽथ गुणश्रेष्ठोऽनन्तदृष्टिर्गुणाकरः धनुर्धरो धनुर्वेदः सच्चिदानन्दविग्रहः जनेश्वरो विनीतात्मा महाकायस्तपस्विराट् अखिलाद्यो विश्वकर्मा विनीतात्मा विशारदः अक्षरः केशवः साक्षी मरीचिः सर्वकामदः कल्याणः प्रकृतिः कल्पः सर्वेशः पुरुषोत्तमः लोकाध्यक्षो गभीरोऽथ सर्वभक्तवरप्रदः ज्योतिरानन्दरूपश्च वह्निः रक्षय आश्रमी भूर्भुवः स्वस्तपो मूर्तिरभिः परशुधृक्स्वराट् बहुश्रुतः सत्यवादी भ्राजिष्णुः सहनो बलः सुखदः कारणं भोक्ता भवबन्धविमोक्षकृत् संसारतारको नेता सर्वदुःखविमोक्षकृत् देवचूडामणिः कुन्दः सुतपा ब्रह्मवर्धनः नित्यो नियतकल्याणः शुद्धात्माथ पुरातनः दुःस्वप्ननाशनो नीतिः किरीटी स्कन्ददर्पहृत् अर्जुनः प्राणः वीरः सहस्रभुजिद्धरिः क्षत्रियान्तकरः शूरः क्षितिभारकरान्तकृत् परस्वधधरो धन्वी रेणुकावाक्यतत्परः वीरः विषमो वीरः पितृवाक्यपरायणः मातृप्राणद ईशश्च धर्मतत्त्वविशारदः पितृक्रोधहरः क्रोधः सप्तजिह्वसमप्रभः स्वभावभद्रः शत्रुघ्नः स्थाणुः शम्भुश्च केशवः स्तविष्ठः स्थविरो बालः सूक्ष्मो लक्ष्यद्युतिर्महान् ब्रह्मचारी विनीतात्मा रुद्राक्षवलयः सुधीः अक्षकर्णः सहस्रांशुर्दीप्तः कैवल्यतत्परः आदित्यः कालरुद्रश्च कालचक्रप्रवर्तकः कवची कुण्डली खड्गी चक्री भीमपराक्रमः मृत्युञ्जयो वीरसिंहो जगदात्मा जगद्गुरुः अमृत्युर्जन्मरहितः कालज्ञानी महापटुः निष्कलंको गुणग्रामो निर्विण्डः स्मररूपधृक् अनिर्वेद्यः सतावर्तो दण्डो दमयिता दमः
प्रधानस्तारको धीमास्तपस्वी भूतसारथिः अहः संवत्सरो योगी संवत्सरकरो द्विजः शाश्वतो लोकनाथश्च साखी दण्डी बलीजटी कालयोगी महानन्दः तिग्ममन्युः सुवर्चसः अमर्षणो मर्षणात्मा प्रशान्तात्मा हुतासनः सर्वावासाः सर्वचारी सर्वाधारो विरोचनः हैमो हेमकरो धर्मो दुर्वासा वासवो यमः उग्रतेजा महातेजा जयो विजयः कालजीत् सहस्रहस्तो विजयो दुर्धरो यज्ञभागभुक् अग्निर्ज्वाली महाज्वालस्त्वति धूमो हुतो हविः स्वस्तिदः स्वस्तिभागश्च महान् भर्गः परो युवा महत्पादो महाहस्तो बृहत्कायो महायशाः महाकटिर्महाग्रीवो महाबाहुर्महाकरः महानासो महाकम्बुर्महामायः पयोनिधिः महावक्षा महौजाश्च महाकेशो महाजनः महामूर्धा महामात्रो महाकर्णो महाहनुः वृक्षाकरो महाकेतुर्महादष्ट्रो महामुखः एकवीरो महावीरो वसुधः कालपूजितः महामेघनिनादी च महाघोषो महाद्युतिः शैवः शैवागमाचारी हैहयानां कुलान्तकः सर्वगुह्यमयो वज्री बहुलः कर्मसाधनः कामी कपिः कामपालः कामदेवः कृतागमः पञ्चविंशतितत्त्वज्ञः सर्वज्ञः सर्वगोचरः लोकनेता महानादः कालयोगी महाबलः असंख्येयो प्रमेयात्मा वीर्यकृद्वीर्यकोविदः वेदवेद्यो वियद्गोप्ता सर्वामरमुनीश्वरः सुरेशः शरणं शर्म शब्दब्रह्मसताङ्गतिः निर्लेपो निष्प्रपञ्चात्मा निर्व्यग्रो व्यग्रनाशनः शुद्धः पूतः शिवारम्भः सहस्रभुजजिद्धरिः निरवध्यपदोपायः सिद्धिदः सिद्धिसाधनः चतुर्भुजो महादेवो व्यूढो रस्को जनेश्वरः द्युमणिस्तरणिर्धन्यः कार्तवीर्यबलापः लक्ष्मणाग्रश्च वन्द्यश्च नरो नारायणः प्रियः एकज्योतिर्निरातङ्को मत्स्यरूपी जनप्रियः सुप्रीतः सुमुखः सूक्ष्मः कूर्मो वाराहकस्तथा व्यापको नारसिंहश्च बलिजिन्मधुसूदनः अपराजितः सर्वसहो भूषणो भूतवाहनः निवृत्तः संवृतः शिल्पी शूद्रः नित्यसुन्दरः स्तव्यः स्तवप्रियः स्तोता व्यासमूर्तिरनाकुलः प्रशान्तबुद्धिरच्छुद्रः सर्वसत्त्वावलम्बनः परमार्थगुरुर्देवो माली संसारसारथिः रसोरसज्ञः सारज्ञः कङ्कणीकृतवासुकिः कृष्णः कृष्णस्तुतो धीरो मायातीतो विमत्सरः महेश्वरो महीभर्ता साकल्यः सर्वरीपतिः तटस्थः कर्णदीक्षादः सुराध्यक्षः सुरारिः ध्येयोग्रधुर्यो धात्रीशो रुचिस्त्रिभुवनेश्वरः कर्माध्यक्षो निरालम्बः सर्वकाम्यः फलप्रदः अव्यक्तलक्षणो व्यक्तो व्यक्ताव्यक्तो विशाम्पतिः त्रिलोकात्मा त्रिलोकेशो जगन्नाथो जनेश्वरः ब्रह्मा हंसश्च रुद्रश्च स्रष्टा हर्ता चतुर्मुखः निर्मदो निरहङ्कारो भृगुवंशोद्भवः शुभः वेदाविधाता द्रुहिणो देवज्ञो देवचिन्तनः कैलासशिखरावासी ब्राह्मणो ब्राह्मणप्रियः अर्थोऽनर्थो महाकोशो ज्येष्ठः श्रेष्ठः शुभाकृतिः बाणारिर्दमनो यज्वा स्निग्धप्रगतिरग्नियः वरशीलो वरगुणः सत्यकीर्तिः कृपाकरः सत्त्ववान् सात्विको धर्मी बुद्धः कल्की सदाश्रयः दर्पणो दर्पः दर्पातीतो दृप्तः प्रवर्तकः अमृतांशोऽमृतवपुर्वाङ्मयः सदसन्मयः निधानगर्भो भूषायी कपिलो विश्वभोजनः प्रभविष्णुर्ग्रसिष्णुश्च चतुर्वर्गफलप्रदः नारसिंहो महाभीमः सर्वः कलिपावनः उग्रः पशुपतिर्भर्गो वैद्यः केशिनिसूदनः गोविन्दो गोपतिर्गोप्ता गोपालो गोपवल्लभः भूतावासो गुहावासः सत्यवासः श्रुतागमः निष्कण्टकः सहस्रार्चिः स्निग्धः प्रकृतिदक्षिणः अकम्पितो गुणग्राही सुप्रीतः प्रीतिवर्धनः पद्मगर्भो महागर्भो वज्रगर्भो जलोद्भवः गभस्तिर्ब्रह्मकृद्ब्रह्म राजराजः स्वयंभुवः सेनानीरग्रणी साधुर्बलस्तालीकरो महान्
पृथिवी वायुरापश्च तेजः खं बहुलोचनः सहस्रमूर्धा देवेन्द्रः सर्वगुह्यमयो गुरुः अविनाशी सुखारामस्त्रिलोकी प्राणधारकः निद्रारूपं च मातन्द्रा धृतिर्मेधा स्वधा हविः होता नेता शिवस्त्राता सप्तजिह्वो विशुद्धपात् स्वाहा हव्यश्च कव्यश्च सतग्नि सतपा सधृक् आरोहश्च निरोहश्च तीर्थः तीर्थकरो हरः चराचरात्मा सूक्ष्मस्तु विभस्वान् सवितामृतं तुष्टिः पुष्टिः कलाकाष्ठा मासः पक्षस्तु वासरः ऋतुर्युगादिकालस्तु लिङ्गमात्माथ शाश्वतः चिरञ्जीवी प्रसन्नात्मा नकुलः प्राणधारकः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं मुक्तिर्लक्ष्मीस्तथा भुक्तिर्विरजा विरजाम्बरः विश्वक्षेत्रं सदा बीजं पुण्यश्रवणकीर्तनः भिक्षुर्भक्ष्यं गृहं दारा यजमानस्य याचकः पक्षी च पक्षवाहश्च मनोवेगो निशाचरः गजः दैत्यः नाकः पुरुहूतः पुरुष्टुतः बान्धवो बन्धुवर्गश्च पिता माता सखा सुतः गायत्री वल्लभः प्रांशुर्मान्धाता भूतभावनः सिद्धार्थकारी सर्वार्थश्छन्दो व्याकरणश्रुतिः स्मृतिर्गाथोपशान्तश्च पुराणः प्राणचञ्चुरः वामनश्च जगत्कालः सुकृतश्च युगाधिपः उद्गीतः प्रणवो भानुः स्कन्दो वैश्रवणस्तथा अन्तरात्मा हृषीकेशः पद्मनाभः स्तुतिप्रियः परस्वधायुधः साखी सिंहगः सिंहवाहनः सिंहनादः सिंहदष्ट्रो नगो मन्दरधृक्सरः सह्याचलनिवासी च महेन्द्रकृतसंश्रयः मनोबुद्धिरहङ्कारः कमलानन्दवर्धनः सनातनतमः स्रग्वी गदी सङ्खीरथाङ्गभृत् निरीहो निर्विकल्पश्च समर्थो नर्धनासनः अकायो भक्तकायश्च माधवोऽथ सुरार्चितः योद्धा जेता महावीर्यः शङ्करः सन्ततः स्तुतः विश्वेश्वरो विश्वमूर्तिर्विश्वरामोऽथ विश्वकृत् आजानुबाहुः सुलभः परं ज्योतिः सनातनः वैकुण्ठः पुण्डरीकाक्षः सर्वभूताशयस्थितः सहस्रशिरसा पुरुषः सहस्राक्षः सहस्रपात् ऊर्ध्वरेता ऊर्ध्वलिङ्गः प्रवरो वरदो वरः उन्मत्तवेशः प्रच्छन्नः सप्तद्वीपमहीप्रदः द्विजधर्मप्रतिष्ठात्मा वेदात्मा वेदकृच्छ्रयः नित्यः सम्पूर्णकामश्च सर्वज्ञः कुशलागमः कृपापेयो स जलधिर्धाता कर्ता परात्परः अचलो निर्मलस्तृप्तः स्वे महिम्नि प्रतिष्ठितः असहायः सहायश्च जगद्धेतुरकारणः मोक्षदः कीर्तिदश्चैव प्रेरकः कीर्तिनायकः अधर्मशत्रुरक्षोभ्यो वामदेवो महाबलः विश्ववीर्यो महावीर्यो श्रीनिवासः शताङ्गतिः स्वर्णवर्णो वराङ्गश्च सद्योगी च द्विजोत्तमः नक्षत्रमालीसुरभिर्विमलो विश्वपावनः वसन्तो माधवो ग्रीष्मो नभस्यो बीजवाहनः निधागस्तपनो मेघो नभो योनिः पराशरः सुखानिलः सुनिष्पन्नः शिशिरो नरवाहनः श्रीगर्भः कारणं जप्यो दुर्गः सत्यपराक्रमः आत्मभूनिरुद्धश्च दत्तात्रेयस्त्रिविक्रमः जमदग्निर्बलनिधिः पुलस्त्यः पुलहोङ्गिराः वर्णिवर्णगुरुश्चण्डः कल्पवृक्षः कलाधरः महेन्द्रो दुर्भरः सिद्धो योगाचार्यो बृहस्पतिः निराकारो विशुद्धात्मा व्याधिहर्ता निरामयः अमोघो निष्ठमथनो मुकुन्दो विगतज्वरः स्वयं ज्योतिर्गुरुतमः सुप्रसादो चलस्तथा चन्द्रः सूर्यः शनिः केतुर्भूमिजः सोमनन्दनः भृगुर्महातपा दीर्घतपाः सिद्धो महागुरुः मन्त्री मन्त्रयिता मन्त्रो माग्मी वसुमना स्थिरः आद्रिरदृश्ययो शम्भुर्माङ्गल्यो मङ्गलो व्रतः जयस्तम्भो जगस्तम्भो बहुरूपो गुणोत्तमः सर्वदेवमयो चिन्त्यो देवतात्मा विरूपधृक् चतुर्वेदश्चतुर्भावश्चतुरश्चतुर्पतिः आद्यन्तशून्यो वैकुण्ठः कर्मसाक्षी फलप्रदः दृढायुधः स्कन्दगुरुः परमेष्ठिपरायणः कुबेरबन्धुः श्रीकण्ठो देवेशः सूर्यतापनः अलुब्धः सर्वशास्त्रज्ञः शास्त्रार्थः परमः पुमान्
अग्नास्यः पृथिवीपादो द्युर्मूर्धा दिक्श्रुतिः परः सोमान्तः कर्णो ब्रह्ममुखः छत्रभुजस्तथा वैश्योरुः शूद्रपादस्तु नदी सर्वाङ्गसन्धिकः जीमूतकेशोऽब्धिकुच्छिस्तु वैकुण्ठो विष्टरस्रवाः क्षेत्रज्ञः तमसः पारि भृगुवंशोद्भवो वनिः आत्मयोनिरैणुकेयो महादेवो गुरुः सुरः एको नैकोऽक्षरः श्रीशः श्रीपतिर्दुःखभेषजं ऋषिकेशोऽथ भगवान् सर्वात्मा विश्वपावनः विश्वकर्मापवर्गोऽथ लम्बोदरशरीरधृक् अक्रोधो द्रोहमोहश्च सर्वतोऽनन्तदृक्तथा कैवल्यदीपः कैवल्यः साक्षी चेताः विभावसुः एकवीरात्मजो भद्रो भद्रः कैटभार्दनः विबुधोऽग्रवरः श्रेष्ठः सर्वदेवोत्तमोत्तमः शिवध्यानरतो दिव्यो नित्ययोगी जितेन्द्रियः कर्मसत्यमृतं चैव भक्तानुग्रहकृद्धरिः सर्गस्थित्यन्तकृद्रामो विद्याराशिर्गुरुत्तमः रेणुकाप्राणलिङ्गञ्च भृगुवंश्यः शतक्रतुः श्रुतिमानेकबन्धुश्च शान्तभद्रः समञ्जसः आध्यात्मविद्यासारश्च कालभक्षो विशृङ्खलः राजेन्द्रो भूपतिर्योगी निर्मायो निर्गुणो गुणी हिरण्मयः पुराणश्च बलभद्रो जगत्प्रदः वेदवेदाङ्गपारज्ञः सर्वकर्मामहेश्वरः फलश्रुतिः एवं नाम्नां सहस्रेण तुष्टाव भृगुवंशजं श्रीरामः पूजयामास प्राणिपातपुरःसरं कोटिसूर्यप्रतीकासो जटामुकुटभूषितः वेदवेदाङ्गपारज्ञः स्वधर्मनिरतः कविः ज्वालामालावृतो धन्वी तुष्टः प्राह रघूत्तमः सर्वैश्वर्यसमायुक्तं तुभ्यं प्रणति रघूत्तमं स्वतेजसो निर्गतं तस्मात् प्राविशद्राघवं ततः यदा विनिर्गतं तेजः ब्रह्माद्याः सकलाः सुराः चेलुश्च ब्रह्मसदनं च कंपे च वसुन्धरा ददाह भार्गवं तेजः प्रान्ते वै शतयोजनाम् अधस्तादूर्ध्वतश्चैव हाहेति कृतवाञ्जनः तदा प्राह महायोगी प्रहसन्निव भार्गवः श्रीभार्गव उवाच मा भैष्टसैनिका रामो मत्तो भिन्नो न नामतः रूपेणा प्रतिमेनापि महदाश्चर्यमद्भुतं संस्तुत्य प्राणयाद्रामः कृताञ्जलिपुटो ब्रवीत् श्रीराम उवाच यद्रूपं भवतो लब्धं सर्वलोकभयङ्करं हितं च जगतां तेन देवानां दुःखनाशनं जनार्दन करोम्यद्य विष्णो भृगुकुलोद्भवः आशिषो देहि विप्रेन्द्र भार्गवस्तदनन्तरम् उवाचाशीर्वचो योगी राघवाय महात्मने परं प्रहर्षमापन्नो भगवान् राममब्रवीत् श्रीभार्गव उवाच धर्मे दृढत्वं युधि शत्रुघातो यशस्तथाद्यं परमं बलञ्च योगप्रियत्वं मम सन्निकर्षः सदास्तु ते राघव राघवेशः तुष्टोऽथ राघवः प्राह मया प्रोक्तं स्तवं तव यः पठेत् शृणुयाद्वापि श्रावयेद्वा द्विजोत्तमान् द्विजेष्वकोपं पितृतः प्रसादं शतं समानामुपभोगयुक्तं कुले प्रसूतिं मातृतः प्रसादं समां प्राप्तिं प्राप्नुयाच्चापि दाक्ष्यं प्रीतिं चाग्र्यां बान्धवानां निरोगं कुलं प्रसूतैः पौत्रवर्गैः समेतम् अश्वमेधसहस्रेण फलं भवति तस्य वै घृताद्यैः स्नापयेद्रामं स्थाल्यां वै कलशे स्थितं नाम्नां सहस्रेणानेन श्रद्धया भार्गवं हरिं सोऽपि यज्ञसहस्रस्य फलं भवति वाञ्छितं पूज्यो भवति रुद्रस्य मम चापि विशेषतः तस्मान्नाम्नां सहस्रेण पूजयेद्यो जगद्गुरुं जपन्नाम्नां सहस्रं च स याति परमां गतिं श्रेयः कीर्तिर्धीर्धृतिस्तुष्टिः सन्ततिश्च निरामया अणिमा लघिमा प्राप्तिरैश्वर्याद्याश्च सिद्धयः सर्वभूतसुहृत्वं च लोके वृद्धिः परामतिः भवेत् प्रातश्च मध्याह्नं सायं च जपतो हरेः
नामानि ध्यायतो राम सान्निध्यं च हरेर्भवेत् अयने विसुवे चैव जपन्त्वा लिख्य पुस्तकं दद्याद् वै यो वैष्णवेभ्यो नष्टबन्धो न जायते न भवेच्च कुले तस्य कश्चिल्लक्ष्मीविवर्जितः वरदो भार्गवस्तस्य लभते च सताङ्गतिम्। ॐ रामः श्रीमान् महाविष्णुर्भार्गवो जमदग्निजः तत्त्वरूपे परं ब्रह्म शाश्वतः सर्वशक्तिधृक् वरेण्यो वरदः सर्वसिद्धिदः कञ्जलोचनः राजेन्द्रश्च सदाचारो जामदग्न्यः परात्परः परमार्थैकनिरतो जितामित्रो जनार्दनः ऋषिप्रवरबन्धश्च दान्तः शत्रुविनाशनः सर्वकर्मा पवित्रश्च अदीनो दीनसाधकः अभिवाद्यो महाभीरस्तपस्वी नियमः प्रियः स्वयंभूः सर्वरूपश्च सर्वात्मा सर्वदृक्प्रभुः ईशानः सर्वदेवादिर्वरीयान् सर्वगोच्युतः सर्वज्ञः सर्ववेदादिः शरण्यः परमेश्वरः ज्ञानभाव्योपरिच्छेद्यः शुचिर्वाग्मी प्रतापवान् जितक्रोधो गुडाकेशो द्युतिर्मानरिमर्दनः रेणुकातनयः साक्षादजितोऽव्यय एव च विपुलांशो महोरस्कोतीन्द्रो वन्द्योदयानिधिः अनादिर्भगवान्निन्द्रः सर्वलोकारिमर्दनः सत्यः सत्यव्रतः सत्यसन्धः परमधार्मिकः लोकात्मा लोककृल्लोकवन्द्यः सर्वमयोनिधिः वस्योदयासुधीर्गोप्ता दक्षः सर्वैकपावनः ब्रह्मण्यो ब्रह्मचारी च ब्रह्मप्रकाशकः सुन्दरो जिनवासश्च ब्रह्मसूत्रधरः समः सौम्यो महर्षिः शान्तश्च मौञ्जी हृद्दण्डधारकः कोदण्डी सर्वजिच्छत्रदर्पः पुण्यवर्धनः कविर्ब्रह्मर्षिवर्धः कमण्डलुधरः कृति महोदारो तुलोभाव्यो जितषड्वर्गमण्डलः कान्तः पुण्यः सुकीर्तिश्च द्विभुजश्चादिपूरुषः अकल्मषो दुराराध्यः सर्वावासः कृतागमः वीर्यवान् स्मितभासी च निवृत्तात्मा पुनर्वसुः अध्यात्मयोगकुशलः सर्वायुधविशारदः यज्ञस्वरूपे यज्ञेशो यज्ञपालः सनातनः घनश्यामः स्मृतिः शूरो जरामरणवर्जितः धीरोदान्तः स्वरूपश्च सर्वतीर्थमयो विधिः वर्णी वर्णाश्रमगुरुः सर्वजित्पुरुषोऽव्ययः शिवशिक्षापरो युक्तः परमात्मा परायणः प्रमाणरूपो दुर्गेयः पूर्णः क्रूरः क्रतुर्विभुः आनन्दोऽथ गुणश्रेष्ठोऽनन्तदृष्टिर्गुणाकरः धनुर्धरो धनुर्वेदः सच्चिदानन्दविग्रहः जनेश्वरो विनीतात्मा महाकायस्तपस्विराट् अखिलाद्यो विश्वकर्मा विनीतात्मा विशारदः अक्षरः केशवः साक्षी मरीचिः सर्वकामदः कल्याणः प्रकृतिः कल्पः सर्वेशः पुरुषोत्तमः लोकाध्यक्षो गभीरोऽथ सर्वभक्तवरप्रदः ज्योतिरानन्दरूपश्च वह्निः रक्षय आश्रमी भूर्भुवः स्वस्तपो मूर्तिरभिः परशुधृक्स्वराट् बहुश्रुतः सत्यवादी भ्राजिष्णुः सहनो बलः सुखदः कारणं भोक्ता भवबन्धविमोक्षकृत् संसारतारको नेता सर्वदुःखविमोक्षकृत् देवचूडामणिः कुन्दः सुतपा ब्रह्मवर्धनः नित्यो नियतकल्याणः शुद्धात्माथ पुरातनः दुःस्वप्ननाशनो नीतिः किरीटी स्कन्ददर्पहृत् अर्जुनः प्राणः वीरः सहस्रभुजिद्धरिः क्षत्रियान्तकरः शूरः क्षितिभारकरान्तकृत् परस्वधधरो धन्वी रेणुकावाक्यतत्परः वीरः विषमो वीरः पितृवाक्यपरायणः मातृप्राणद ईशश्च धर्मतत्त्वविशारदः पितृक्रोधहरः क्रोधः सप्तजिह्वसमप्रभः स्वभावभद्रः शत्रुघ्नः स्थाणुः शम्भुश्च केशवः स्तविष्ठः स्थविरो बालः सूक्ष्मो लक्ष्यद्युतिर्महान् ब्रह्मचारी विनीतात्मा रुद्राक्षवलयः सुधीः अक्षकर्णः सहस्रांशुर्दीप्तः कैवल्यतत्परः आदित्यः कालरुद्रश्च कालचक्रप्रवर्तकः
कवचे कुण्डली खड्गे चक्रे भीमपराक्रमः मृत्युञ्जयो वीरसिंहो जगदात्मा जगद्गुरुः अमृत्युर्जन्मरहितः कालज्ञानी महापटुः निष्कलङ्को गुणग्रामो निर्विण्डः स्मररूपधृक् अनिर्वेद्यः सतावर्तो दण्डो दमयिता दमः प्रधानस्तारको धीमास्तपस्वी भूतसारथिः अहः संवत्सरो योगी संवत्सरकरो द्विजः शाश्वतो लोकनाथश्च साखी दण्डी बलिजटी कालयोगी महानन्दः तिग्ममन्युः सुवर्चसः अमर्षणो मर्षणात्मा प्रशान्तात्मा हुतासनः सर्वावासाः सर्वचारी सर्वाधारो विरोचनः हैमो हेमकरो धर्मो दुर्वासा वासवो यमः उग्रतेजा महातेजा जयो विजयः कालजित् सहस्रहस्तो विजयो दुर्धरो यज्ञभागभुक् अग्निर्ज्वाली महाज्वालस्त्वति धूमो हुतो हविः स्वस्तिदः स्वस्तिभागश्च महान् भर्गः परो युवा महत्पादो महाहस्तो बृहत्कायो महायशाः महाकटिर्महाग्रीवो महाबाहुर्महाकरः महानासो महाकम्बुर्महामायः पयोनिधिः महावक्षा महौजाश्च महाकेशो महाजनः महामूर्धा महामात्रो महाकर्णो महाहनुः वृक्षाकरो महाकेतुर्महादष्ट्रो महामुखः एकवीरो महावीरो वसुधः कालपूजितः महामेघनिनादी च महाघोषो महाद्युतिः शैवः शैवागमाचारी हैहयानां कुलान्तकः सर्वगुह्यमयो वज्री बहुलः कर्मसाधनः कामी कपिः कामपालः कामदेवः कृतागमः पञ्चविंशतितत्त्वज्ञः सर्वज्ञः सर्वगोचरः लोकनेता महानादः कालयोगी महाबलः असंख्येयो प्रमेयात्मा वीर्यकृद्वीर्यकोविदः वेदवेद्यो वियद्गोप्ता सर्वामरमुनीश्वरः सुरेशः शरणं शर्म शब्दब्रह्मशताङ्गतिः निर्लेपो निष्प्रपञ्चात्मा निर्व्यग्रो व्यग्रनाशनः शुद्धः पूतः शिवारम्भः सहस्रभुजजिद्धरिः निरवध्यपदोपायः सिद्धिदः सिद्धिसाधनः चतुर्भुजो महादेवो व्यूढो रस्को जनेश्वरः द्युमणिस्तरणिर्धन्यः कार्तवीर्यबलापः लक्ष्मणाग्रश्च वन्द्यश्च नरो नारायणः प्रियः एकज्योतिर्निरातङ्को मत्स्यरूपी जनप्रियः सुप्रीतः सुमुखः सूक्ष्मः कूर्मो वाराहकस्तथा व्यापको नारसिंहश्च बलिजिन्मधुसूदनः अपराजितः सर्वसहो भूषणो भूतवाहनः निवृत्तः संवृतः शिल्पी शूद्रः नित्यसुन्दरः स्तव्यः स्तवप्रियः स्तोता व्यासमूर्तिरनाकुलः प्रशान्तबुद्धिरच्छुद्रः सर्वसत्त्वावलम्बनः परमार्थगुरुर्देवो माली संसारसारथिः रसोरसज्ञः सारज्ञः कङ्कणीकृतवासुकिः कृष्णः कृष्णस्तुतो धीरो मायातीतो विमत्सरः महेश्वरो महीभर्ता साकल्यः सर्वरीपतिः तटस्थः कर्णदीक्षादः सुराध्यक्षः सुरारिः ध्येयोग्रधुर्यो धात्रीसो रुचिस्त्रिभुवनेश्वरः कर्माध्यक्षो निरालम्बः सर्वकाम्यः फलप्रदः अव्यक्तलक्षणो व्यक्तो व्यक्ताव्यक्तो विशाम्पतिः त्रिलोकात्मा त्रिलोकेशो जगन्नाथो जनेश्वरः ब्रह्मा हंसश्च रुद्रश्च स्रष्टा हर्ता चतुर्मुखः निर्मदो निरहङ्कारो भृगुवंशोद्भवः शुभः वेदाविधाता द्रुहिणो देवज्ञो देवचिन्तनः कैलासशिखरावासी ब्राह्मणो ब्राह्मणप्रियः अर्थोऽनर्थो महाकोशो ज्येष्ठः श्रेष्ठः शुभाकृतिः बाणारिर्दमनो यज्वा स्निग्धप्रगतिरग्नियः वरशीलो वरगुणः सत्यकीर्तिः कृपाकरः सत्त्ववान् सात्विको धर्मी बुद्धः कल्की सदाश्रयः दर्पणो दर्पः दर्पातीतो दृप्तः प्रवर्तकः अमृतांशोऽमृतवपुर्वाङ्मयः सदसन्मयः निधानगर्भो भूषायी कपिलो विश्वभोजनः प्रभविष्णुर्ग्रसिष्णुश्च चतुर्वर्गफलप्रदः नारसिंहो महाभीमः सर्वः कलिपावनः उग्रः पशुपतिर्भर्गो वैद्यः केशिनिसूदनः गोविन्दो गोपतिर्गोप्ता गोपालो गोपवल्लभः भूतावासो गुहावासः सत्यवासः श्रुतागमः
निष्कण्टकः सहस्रार्चिः स्निग्धः प्रकृतिदक्षिणः अकम्पितो गुणग्राही सुप्रीतः प्रीतिवर्धनः पद्मगर्भो महागर्भो वज्रगर्भो जलोद्भवः गभस्तिर्ब्रह्मकृद्ब्रह्म राजराजः स्वयंभुवः सेनानीरग्रणी साधुर्बलस्तालीकरो महान् पृथिवी वायुरापश्च तेजः खं बहुलोचनः सहस्रमूर्धा देवेन्द्रः सर्वगुह्यमयो गुरुः अविनाशी सुखारामस्त्रिलोकी प्राणधारकः निद्रारूपं च मातन्द्रा धृतिर्मेधा स्वधा हविः होता नेता शिवस्त्राता सप्तजिह्वो विशुद्धपात् स्वाहा हव्यश्च कव्यश्च सतघ्नि सतपासधृक् आरोहश्च निरोहश्च तीर्थः तीर्थकरो हरः चराचरात्मा सूक्ष्मस्तु बिभस्वान् सवितामृतं तुष्टिः पुष्टिः कलाकाष्ठा मासः पक्षस्तु वासरः ऋतुर्युगादिकालस्तु लिङ्गमात्माथ शाश्वतः चिरञ्जीवी प्रसन्नात्मा नकुलः प्राणधारकः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं मुक्तिर्लक्ष्मीस्तथा भुक्तिर्विरजा विरजाम्बरः विश्वक्षेत्रं सदा बीजं पुण्यश्रवणकीर्तनः भिक्षुर्भक्ष्यं गृहं दारा यजमानश्च याचकः पक्षी च पक्षवाहश्च मनोवेगो निशाचरः गजः दैत्यः नाकः पुरुहूतः पुरुष्टुतः बान्धवो बन्धुवर्गश्च पिता माता सखा सुतः गायत्री वल्लभः प्रांशुर्मान्धाता भूतभावनः सिद्धार्थकारी सर्वार्थश्छन्दो व्याकरणश्रुतिः स्मृतिर्गाथोपशान्तश्च पुराणः प्राणचञ्चुरः वामनश्च जगत्कालः सुकृतश्च युगाधिपः उद्गीतः प्रणवो भानुः स्कन्दो वैश्रवणस्तथा अन्तरात्मा हृषीकेशः पद्मनाभः स्तुतिप्रियः परस्वधायुधः साखी सिंहगः सिंहवाहनः सिंहनादः सिंहदष्ट्रो नगो मन्दरधृक्सरः सह्याचलनिवासी च महेन्द्रकृतसंश्रयः मनोबुद्धिरहङ्कारः कमलानन्दवर्धनः सनातनतमः स्रग्वी गदी सङ्खीरथाङ्गभृत् निरीहो निर्विकल्पश्च समर्थो नर्धनासनः अकायो भक्तकायश्च माधवोऽथ सुरार्चितः योद्धा जेता महावीर्यः शङ्करः सन्ततः स्तुतः विश्वेश्वरो विश्वमूर्तिर्विश्वरामोऽथ विश्वकृत् आजानुबाहुः सुलभः परं ज्योतिः सनातनः वैकुण्ठः पुण्डरीकाक्षः सर्वभूताशयस्थितः सहस्रशिरसा पुरुषः सहस्राक्षः सहस्रपात् ऊर्ध्वरेता ऊर्ध्वलिङ्गः प्रवरो वरदो वरः उन्मत्तवेशः प्रच्छन्नः सप्तद्वीपमहीप्रदः द्विजधर्मप्रतिष्ठात्मा वेदात्मा वेदकृच्छ्रयः नित्यः सम्पूर्णकामश्च सर्वज्ञः कुशलागमः कृपापेयो स जलधिर्धाता कर्ता परात्परः अचलो निर्मलस्तृप्तः स्वे महिम्नि प्रतिष्ठितः असहायः सहायश्च जगद्धेतुरकारणः मोक्षदः कीर्तिदश्चैव प्रेरकः कीर्तिनायकः अधर्मशत्रुरक्षोभ्यो वामदेवो महाबलः विश्ववीर्यो महावीर्यो श्रीनिवासः सताङ्गतिः स्वर्णवर्णो वराङ्गश्च सद्योगी च द्विजोत्तमः नक्षत्रमालीसुरभिर्विमलो विश्वपावनः वसन्तो माधवो ग्रीष्मो नभस्यो बीजवाहनः निधागस्तपनो मेघो नभो योनिः पराशरः सुखानिलः सुनिष्पन्नः शिशिरो नरवाहनः श्रीगर्भः कारणं जप्यो दुर्गः सत्यपराक्रमः आत्मभूनिरुद्धश्च दत्तात्रेयस्त्रिविक्रमः जमदग्निर्बलनिधिः पुलस्त्यः पुलहोङ्गिराः वर्णिवर्णगुरुश्चण्डः कल्पवृक्षः कलाधरः महेन्द्रो दुर्भरः सिद्धो योगाचार्यो बृहस्पतिः निराकारो विशुद्धात्मा व्याधिहर्ता निरामयः अमोघो निष्ठमथनो मुकुन्दो विगतज्वरः स्वयं ज्योतिर्गुरुतमः सुप्रसादो चलस्तथा चन्द्रः सूर्यः शनिः केतुर्भूमिजः सोमनन्दनः भृगुर्महातपा दीर्घतपाः सिद्धो महागुरुः मन्त्री मन्त्रयिता मन्त्रो माग्मी वसुमना स्थिरः आद्रिरदृश्ययो शम्भुर्माङ्गल्यो मङ्गलो व्रतः जयस्तम्भो जगस्तम्भो बहुरूपो गुणोत्तमः सर्वदेवमयो चिन्त्यो देवतात्मा विरूपधृक्
चतुर्वेदश्चतुर्भावश्चतुरश्चतुर्पतिः आद्यन्तशून्यो वैकुण्ठः कर्मसाक्षी फलप्रदः दृढायुधः स्कन्दगुरुः परमेष्ठिपरायणः कुबेरबन्धुः श्रीकण्ठो देवेशः सूर्यतापनः अलुब्धः सर्वशास्त्रज्ञः शास्त्रार्थः परमः पुमान् अग्नास्यः पृथिवीपादो द्युर्मूर्धा दिक्श्रुतिः परः सोमान्तःकरणो ब्रह्ममुखः छत्रभुजस्तथा वैश्योरुः शूद्रपादस्तु नदी सर्वाङ्गसन्धिकः जीमूतकेशोऽब्धिकुच्छिस्तु वैकुण्ठोऽभिष्टरस्रवाः क्षेत्रज्ञः तमसः पारि भृगुवंशोद्भवो वनिः आत्मयोनिरैणुकेयो महादेवो गुरुः सुरः एको नैकोऽक्षरः श्रीशः श्रीपतिर्दुःखभेषजं ऋषिकेशोऽथ भगवान् सर्वात्मा विश्वपावनः विश्वकर्मा पवर्गोऽथ लम्बोदरशरीरधृक् अक्रोधो द्रोहमोहश्च सर्वतोऽनन्तदृक्तथा कैवल्यदीपः कैवल्यः साक्षी चेताः विभावसुः एकवीरात्मजो भद्रो भद्रः कैटभार्दनः विबुधोऽग्रवरः श्रेष्ठः सर्वदेवोत्तमोत्तमः शिवध्यानरतो दिव्यो नित्ययोगी जितेन्द्रियः कर्मसत्यमृतं चैव भक्तानुग्रहकृद्धरिः सर्गस्थित्यन्तकृद्रामो विद्याराशिर्गुरुत्तमः रेणुकाप्राणलिङ्गं च भृगुवंश्यः शतक्रतुः श्रुतिमानेकबन्धुश्च शान्तभद्रः समञ्जसः आध्यात्मविद्यासारश्च कालभक्षो विशृङ्खलः राजेन्द्रो भूपतिर्योगी निर्मायो निर्गुणो गुणी हिरण्मयः पुराणश्च बलभद्रो जगत्प्रदः वेदवेदाङ्गपारज्ञः सर्वकर्मा महेश्वरः फलश्रुतिः एवं नाम्नां सहस्रेण तुष्टाव भृगुवंशजं श्रीरामः पूजयामास प्राणिपातपुरःसरं कोटिसूर्यप्रतीकासो जटामुकुटभूषितः वेदवेदाङ्गपारज्ञः स्वधर्मनिरतः कविः ज्वालामालावृतो धन्वी तुष्टः प्राहरघूत्तमः सर्वैश्वर्यसमायुक्तं तुभ्यं प्रणतिरघूत्तमं स्वतेजसो निर्गतं तस्मात् प्राविशद्राघवं ततः यदा विनिर्गतं तेजः ब्रह्माद्याः सकलाः सुराः चेलुश्च ब्रह्मसदनं च कम्पे च वसुन्धरा ददाह भार्गवं तेजः प्रान्ते वै शतयोजनाम् अधस्तादूर्ध्वतश्चैव हाहेति कृतवाञ्जनः तदा प्राह महायोगी प्रहसन्निव भार्गवः श्रीभार्गव उवाच मा भैष्टसैनिका रामो मत्तो भिन्नो न नामतः रूपेणा प्रतिमेनापि महदाश्चर्यमद्भुतं संस्तुत्य प्राणयाद्रामः कृताञ्जलिपुटो ब्रवीत् श्रीराम उवाच यद्रूपं भवतो लब्धं सर्वलोकभयङ्करं हितं च जगतां तेन देवानां दुःखनाशनं जनार्दन करोम्यद्य विष्णो भृगुकुलोद्भवः आशिषो देहि विप्रेन्द्र भार्गवस्तदनन्तरम् उवाचाशीर्वचो योगी राघवाय महात्मने परं प्रहर्षमापन्नो भगवान् राममब्रवीत् श्रीभार्गव उवाच धर्मे दृढत्वं युधि शत्रुघातो यशस्तथाद्यं परमं बलञ्च योगप्रियत्वं मम सन्निकर्षः सदास्तु ते राघव राघवेशः तुष्टोऽथ राघवः प्राह मया प्रोक्तं स्तवं तव यः पठेत् शृणुयाद्वापि श्रावयेद्वा द्विजोत्तमान् द्विजेष्वकोपं पितृतः प्रसादं शतं समानामुपभोगयुक्तं कुले प्रसूतिं मातृतः प्रसादं समां प्राप्तिं प्राप्नुयाच्चापि दाक्ष्यं प्रीतिं चाग्र्यां बान्धवानां निरोगं कुलं प्रसूतैः पौत्रवर्गैः समेतम् अश्वमेधसहस्रेण फलं भवति तस्य वै घृताद्यैः स्नापयेद्रामं स्थाल्यां वै कलशे स्थितं नाम्नां सहस्रेणानेन श्रद्धया भार्गवं हरिं सोऽपि यज्ञसहस्रस्य फलं भवति वाञ्छितं पूज्यो भवति रुद्रस्य मम चापि विशेषतः तस्मान्नाम्नां सहस्रेण पूजयेद्यो जगद्गुरुं
जपन्नाम्नां सहस्रं च स याति परमां गतिं। श्रेयः कीर्तिर्धीर्धृतिस्तुष्टिः सन्ततिश्च निरामया अणिमा लघिमा प्राप्तिरैश्वर्याद्याश्च सिद्धयः। सर्वभूतसुहृत्वं च लोके वृद्धिः परामतिः। भवेत् प्रातश्च मध्याह्नं सायं च जपतो हरेः। नामानि ध्यायतो राम सान्निध्यं च हरेर्भवेत्। अयने विसुवे चैव जपन्त्वालिख्य पुस्तकं। दद्याद् वै यो वैष्णवेभ्यो नष्टबन्धो न जायते। न भवेच्च कुले तस्य कश्चिल्लक्ष्मीविवर्जितः। वरदो भार्गवस्तस्य लभते च सतां गतिम्। ॐ रामः श्रीमान् महाविष्णुर्भार्गवो जमदग्निजः। तत्त्वरूपे परं ब्रह्म शाश्वतः सर्वशक्तिधृक्। वरेण्यो वरदः सर्वसिद्धिदः कञ्जलोचनः। राजेन्द्रश्च सदाचारो जामदग्न्यः परात्परः। परमार्थैकनिरतो जितामित्रो जनार्दनः। ऋषिप्रवरबन्धश्च दान्तः शत्रुविनाशनः। सर्वकर्मापवित्रश्च अदीनो दीनसाधकः। अभिवाद्यो महाभीरस्तपस्वी नियमः प्रियः। स्वयंभूः सर्वरूपश्च सर्वात्मा सर्वदृक्प्रभुः। ईशानः सर्वदेवादिर्वरीयान् सर्वगोच्युतः। सर्वज्ञः सर्ववेदादिः शरण्यः परमेश्वरः। ज्ञानभाव्यो परिच्छेद्यः शुचिर्वाग्मी प्रतापवान्। जितक्रोधो गुडाकेशो द्यतुर्मानरिमर्दनः। रेणुकातनयः साक्षादजितोऽव्यय एव च। विपुलांशो महोरस्कोतीन्द्रो वन्द्यो दयानिधिः। अनादिर्भगवान्निन्द्रः सर्वलोकारिमर्दनः। सत्यः सत्यव्रतः सत्यसन्धः परमधार्मिकः। लोकात्मा लोककृल्लोकवन्द्यः सर्वमयोनिधिः। वस्यो दयासुधीर्गोप्ता दक्षः सर्वैकपावनः। ब्रह्मण्यो ब्रह्मचारी च ब्रह्मप्रकाशकः। सुन्दरो जिनवासश्च ब्रह्मसूत्रधरः समः। सौम्यो महर्षिः शान्तश्च मौञ्जी भृद्दण्डधारकः। कोदण्डी सर्वजिच्छत्रदर्पः पुण्यवर्धनः। कविर्ब्रह्मर्षिवर्धः कमण्डलुधरः कृति। महोदारो तु लोभाव्यो जितषड्वर्गमण्डलः। कान्तः पुण्यः सुकीर्तिश्च द्विभुजश्चादिपूरुषः। अकल्मषो दुराराध्य सर्वावासः कृतागमः। वीर्यवान् स्मितभाषी च निवृत्तात्मा पुनर्वसुः। अध्यात्मयोगकुशलः सर्वायुधविशारदः। यज्ञस्वरूपे यज्ञेशो यज्ञपालः सनातनः। घनश्यामः स्मृतिः शूरो जरामरणवर्जितः। धीरोदान्तः स्वरूपश्च सर्वतीर्थमयो विधिः। वर्णी वर्णाश्रमगुरुः सर्वजित्पुरुषोऽव्ययः। शिवशिक्षापरो युक्तः परमात्मा परायणः। प्रमाणरूपो दुर्गेयः पूर्णः क्रूरः क्रतुर्विभुः। आनन्दोऽथ गुणश्रेष्ठोऽनन्तदृष्टिर्गुणाकरः। धनुर्धरो धनुर्वेदः सच्चिदानन्दविग्रहः। जनेश्वरो विनीतात्मा महाकायस्तपस्विराट्। अखिलाद्यो विश्वकर्मा विनीतात्मा विशारदः। अक्षरः केशवः साक्षी मरीचिः सर्वकामदः। कल्याणः प्रकृतिः कल्पः सर्वेशः पुरुषोत्तमः। लोकाध्यक्षो गभीरोऽथ सर्वभक्तवरप्रदः। ज्योतिरानन्दरूपश्च वह्निः रक्षय आश्रमी। भूर्भुवः स्वस्तपो मूर्तिरभिः परशुधृक्स्वराट्। बहुश्रुतः सत्यवादी भ्राजिष्णुः सहनो बलः। सुखदः कारणं भोक्ता भवबन्धविमोक्षकृत्। संसारतारको नेता सर्वदुःखविमोक्षकृत्। देवचूडामणिः कुन्दः सुतपा ब्रह्मवर्धनः। नित्यो नियतकल्याणः शुद्धात्माथ पुरातनः। दुःस्वप्ननाशनो नीतिः किरीटी स्कन्ददर्पहृत्। अर्जुनः प्राणः वीरः सहस्रभुजिद्धरिः। क्षत्रियान्तकरः शूरः क्षितिभारकरान्तकृत्। परस्वधधरो धन्वी रेणुकावाक्यतत्परः। वीरः विषमो वीरः पितृवाक्यपरायणः। मातृप्राणद ईशश्च धर्मतत्त्वविशारदः।
पितृक्रोधहरः क्रोधः सप्तजिह्वसमप्रभः स्वभावभद्रः शत्रुघ्नः स्थाणुः शम्भुश्च केशवः स्तविष्ठः स्थविरो बालः सूक्ष्मो लक्ष्यद्युतिर्महान् ब्रह्मचारी विनीतात्मा रुद्राक्षवलयः सुधीः अक्षकर्णः सहस्रांशुर्दीप्तः कैवल्यतत्परः आदित्यः कालरुद्रश्च कालचक्रप्रवर्तकः कवची कुण्डली खड्गे चक्रे भीमपराक्रमः मृत्युञ्जयो वीरसिंहो जगदात्मा जगद्गुरुः अमृत्युर्जन्मरहितः कालज्ञानी महापटुः निष्कलङ्को गुणग्रामो निर्विण्डः स्मररूपधृक् अनिर्वेद्यः सतावर्तो दण्डो दमयिता दमः प्रधानस्तारको धीमास्तपस्वी भूतसारथिः अहः संवत्सरो योगी संवत्सरकरो द्विजः शाश्वतो लोकनाथश्च साखी दण्डी बलीजटी कालयोगी महानन्दः तिग्ममन्युः सुवर्चसः अमर्षणो मर्षणात्मा प्रशान्तात्मा हुतासनः सर्वावासाः सर्वचारी सर्वाधारो विरोचनः हैमो हेमकरो धर्मो दुर्वासा वासवो यमः उग्रतेजा महातेजा जयो विजयः कालजित् सहस्रहस्तो विजयो दुर्धरो यज्ञभागभुक् अग्निर्ज्वाली महाज्वालस्त्वतिधूमो हुतो हविः स्वस्तिदः स्वस्तिभागश्च महान् भर्गः परो युवा महत्पादो महाहस्तो बृहत्कायो महायशाः महाकटिर्महाग्रीवो महाबाहुर्महाकरः महानासो महाकम्बुर्महामायः पयोनिधिः महावक्षा महौजाश्च महाकेशो महाजनः महामूर्धा महामात्रो महाकर्णो महाहनुः वृक्षाकरो महाकेतुर्महादश्रो महामुखः एकवीरो महावीरो वसुधः कालपूजितः महामेघनिनादी च महाघोषो महाद्युतिः शैवः शैवागमाचारी हैहयानां कुलान्तकः सर्वगुह्यमयो वज्री बहुलः कर्मसाधनः कामी कपिः कामपालः कामदेवः कृतागमः पञ्चविंशतितत्त्वज्ञः सर्वज्ञः सर्वगोचरः लोकनेता महानादः कालयोगी महाबलः असङ्ख्येयो प्रमेयात्मा वीर्यकृद्वीर्यकोविदः वेदवेद्यो वियद्गोप्ता सर्वामरमुनीश्वरः सुरेशः शरणं शर्म शब्दब्रह्मसताङ्गतिः निर्लेपो निष्प्रपञ्चात्मा निर्व्यग्रो व्यग्रनाशनः शुद्धः पूतः शिवारम्भः सहस्रभुजजिद्धरिः निरवध्यपदोपायः सिद्धिदः सिद्धिसाधनः चतुर्भुजो महादेवो व्यूढो रस्को जनेश्वरः द्योमणिस्तरणिर्धन्यः कार्तवीर्यबलापः लक्ष्मणाग्रश्च वन्द्यश्च नरो नारायणः प्रियः एकज्योतिर्निरातङ्को मत्स्यरूपी जनप्रियः सुप्रीतः सुमुखः सूक्ष्मः कूर्मो वाराहकस्तथा व्यापको नारसिंहश्च बलिजिन्मधुसूदनः अपराजितः सर्वसहो भूषणो भूतवाहनः निवृत्तः संवृतः शिल्पी शूद्रः नित्यसुन्दरः स्तभ्यः स्तवप्रियः स्तोता व्यासमूर्तिरनाकुलः प्रशान्तबुद्धिरच्छुद्रः सर्वसत्त्वावलम्बनः परमार्थगुरुर्देवो माली संसारसारथिः रसोरसज्ञः सारज्ञः कङ्कणीकृतवासुकिः कृष्णः कृष्णस्तुतो धीरो मायातीतो विमत्सरः महेश्वरो महीभर्ता साकल्यः सर्वरीपतिः तटस्थः कर्णदीक्षादः सुराध्यक्षः सुरारिः ध्येयोग्रधुर्यो धात्रीशो रुचिस्त्रिभुवनेश्वरः कर्माध्यक्षो निरालम्बः सर्वकाम्यः फलप्रदः अव्यक्तलक्षणो व्यक्तो व्यक्ताव्यक्तो विशाम्पतिः त्रिलोकात्मा त्रिलोकेशो जगन्नाथो जनेश्वरः ब्रह्मा हंसश्च रुद्रश्च स्रष्टा हर्ता चतुर्मुखः निर्मदो निरहङ्कारो भृगुवंशोद्भवः शुभः वेदाविधाता द्रुहिणो देवज्ञो देवचिन्तनः कैलासशिखरावासी ब्राह्मणो ब्राह्मणप्रियः अर्थोऽनर्थो महाकोशो ज्येष्ठः श्रेष्ठः शुभाकृतिः बाणारिर्दमनो यज्वा स्निग्धप्रगतिरग्नियः वरशीलो वरगुणः सत्यकीर्तिः कृपाकरः सत्त्ववान् सात्विको धर्मी बुद्धः कल्की सदाश्रयः दर्पणो दर्पः दर्पातीतो दृप्तः प्रवर्तकः अमृतांशोऽमृतवपुर्वाङ्मयः सदसन्मयः
निधानगर्भो भूसायी कपिलो विश्वभोजनः प्रभविष्णुर्ग्रसिष्णुश्च चतुर्वर्गफलप्रदः नारसिंहो महाभीमः सर्वः कलिपावनः उग्रः पशुपतिर्भर्गो वैद्यः केशिनिसूदनः गोविन्दो गोपतिर्गोप्ता गोपालो गोपवल्लभः भूतावासो गुहावासः सत्यवासः श्रुतागमः निष्कण्टकः सहस्रार्चिः स्निग्धः प्रकृतिदक्षिणः अकम्पितो गुणग्राही सुप्रीतः प्रीतिवर्धनः पद्मगर्भो महागर्भो वज्रगर्भो जलोद्भवः गभस्तिर्ब्रह्मकृद्ब्रह्म राजराजः स्वयंभुवः सेनानीरग्रणी साधुर्बलस्तालीकरो महान् पृथिवी वायुरापश्चा तेजः खं बहुलोचनः सहस्रमूर्धा देवेन्द्रः सर्वगुह्यमयो गुरुः अविनाशी सुखारामस्त्रिलोकी प्राणधारकः निद्रारूपं च मातन्द्रा धृतिर्मेधा स्वधा हविः होता नेता शिवस्त्राता सप्तजिह्वो विशुद्धपात् स्वाहा हव्यश्च कव्यश्च शतघ्नि शतपाशधृक् आरोहश्च निरोहश्च तीर्थः तीर्थकरो हरः चराचरात्मा सूक्ष्मस्तु बिभस्वान् सवितामृतं तुष्टिः पुष्टिः कलाकाष्ठा मासः पक्षस्तु वासरः ऋतुर्युगादिकालस्तु लिङ्गमात्माथ शाश्वतः चिरञ्जीवी प्रसन्नात्मा नकुलः प्राणधारकः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं मुक्तिर्लक्ष्मीस्तथा भुक्तिर्विरजा विरजाम्बरः विश्वक्षेत्रं सदा बीजं पुण्यश्रवणकीर्तनः भिक्षुर्भक्ष्यं गृहं दारा यजमानश्च याचकः पक्षे च पक्षवाहश्च मनोवेगो निशाचरः गजः दैत्यः नाकः पुरुहूतः पुरुष्टुतः बान्धवो बन्धुवर्गश्च पिता माता सखा सुतः गायत्री वल्लभः प्रांशुर्मान्धाता भूतभावनः सिद्धार्थकारी सर्वार्थश्छन्दो व्याकरणश्रुतिः स्मृतिर्गाथोपशान्तश्च पुराणः प्राणचञ्चुरः वामनश्च जगत्कालः सुकृतश्च युगाधिपः उद्गीतः प्रणवो भानुस्कन्दो वैश्रवणस्तथा अन्तरात्मा हृषीकेशः पद्मनाभः स्तुतिप्रियः परस्वधायुधः साखी सिंहगः सिंहवाहनः सिंहनादः सिंहदष्ट्रो नगो मन्दरधृक्सरः सह्याचलनिवासी च महेन्द्रकृतसंश्रयः मनोबुद्धिरहङ्कारः कमलानन्दवर्धनः सनातनतमः स्रग्वी गदी सङ्खीरथाङ्गभृत् निरीहो निर्विकल्पश्च समर्थो नर्धनासनः अकायो भक्तकायश्च माधवोऽथ सुरार्चितः योद्धा जेता महावीर्यः शङ्करः सन्ततः स्तुतः विश्वेश्वरो विश्वमूर्तिर्विश्वरामोऽथ विश्वकृत् आजानुबाहुः सुलभः परं ज्योतिः सनातनः वैकुण्ठः पुण्डरीकाक्षः सर्वभूताशयस्थितः सहस्रशिरसा पुरुषः सहस्राक्षः सहस्रपात् ऊर्ध्वरेता ऊर्ध्वलिङ्गः प्रवरो वरदो वरः उन्मत्तवेशः प्रच्छन्नः सप्तद्वीपमहीप्रदः द्विजधर्मप्रतिष्ठात्मा वेदात्मा वेदकृच्छ्रयः नित्यः सम्पूर्णकामश्च सर्वज्ञः कुशलागमः कृपापेयो स जलधिर्धाता कर्ता परात्परः अचलो निर्मलस्तृप्तः स्वे महिम्नि प्रतिष्ठितः असहायः सहायश्च जगद्धेतुरकारणः मोक्षदः कीर्तिदश्चैव प्रेरकः कीर्तिनायकः अधर्मशत्रुरक्षोभ्यो वामदेवो महाबलः विश्ववीर्यो महावीर्यो श्रीनिवासः शताङ्गतिः स्वर्णवर्णो वराङ्गश्च सद्योगी च द्विजोत्तमः नक्षत्रमालीसुरभिर्विमलो विश्वपावनः वसन्तो माधवो ग्रीष्मो नभस्यो बीजवाहनः निधागस्तपनो मेघो नभो योनिः पराशरः सुखानिलः सुनिष्पन्नः शिशिरो नरवाहनः श्रीगर्भः कारणं जप्यो दुर्गः सत्यपराक्रमः आत्मभूनिरुद्धश्च दत्तात्रेयस्त्रिविक्रमः जमदग्निर्बलनिधिः पुलस्त्यः पुलहोङ्गिराः वर्णिवर्णगुरुश्चण्डः कल्पवृक्षः कलाधरः महेन्द्रो दुर्भरः सिद्धो योगाचार्यो बृहस्पतिः निराकारो विशुद्धात्मा व्याधिहर्ता निरामयः अमोघो निष्ठमथनो मुकुन्दो विगतज्वरः स्वयं ज्योतिर्गुरुतमः सुप्रसादो चलस्तथा
चन्द्रः सूर्यः शनिः केतुर्भूमिजः सोमनन्दनः भृगुर्महातपा दीर्घतपाः सिद्धो महागुरुः मन्त्री मन्त्रयिता मन्त्रो माग्मी वसुमना स्थिरः अद्रिरदृश्ययो शम्भुर्माङ्गल्यो मङ्गलो व्रतः जयस्तम्भो जगस्तम्भो बहुरूपो गुणोत्तमः सर्वदेवमयो चिन्त्यो देवतात्मा विरूपधृक् चतुर्वेदश्चतुर्भावश्चतुरश्चतुर्पतिः आद्यन्तशून्यो वैकुण्ठः कर्मसाक्षी फलप्रदः दृढायुधः स्कन्दगुरुः परमेष्ठिपरायणः कुबेरबन्धुः श्रीकण्ठो देवेशः सूर्यतापनः अलुब्धः सर्वशास्त्रज्ञः शास्त्रार्थः परमः पुमान् अग्नास्यः पृथिवीपादो द्युर्मूर्धादिक्श्रुतिः परः सोमान्तःकरणो ब्रह्ममुखः छत्रभुजस्तथा वैश्योरुः शूद्रपादस्तु नदी सर्वाङ्गसन्धिकः जीमूतकेशोऽब्धिकुच्छिस्तु वैकुण्ठो विष्टरस्रवाः क्षेत्रज्ञः तमसः पारि भृगुवंशोद्भवो वनिः आत्मयोनिरैणुकेयो महादेवो गुरुः सुरः एको नैकोऽक्षरः श्रीशः श्रीपतिर्दुःखभेषजं ऋषिकेशोऽथ भगवान् सर्वात्मा विश्वपावनः विश्वकर्मा पवर्गोऽथ लम्बोदरशरीरधृक् अक्रोधो द्रोहमोहश्च सर्वतोऽनन्तदृक् तथा कैवल्यदीपः कैवल्यः साक्षी चेताः विभावसुः एकवीरात्मजो भद्रो भद्रः कैटभार्दनः विबुधोऽग्रवरः श्रेष्ठः सर्वदेवोत्तमोत्तमः शिवध्यानरतो दिव्यो नित्ययोगी जितेन्द्रियः कर्मसत्यमृतं चैव भक्तानुग्रहकृद्धरिः सर्गस्थित्यन्तकृद्रामो विद्याराशिर्गुरुत्तमः रेणुकाप्राणलिङ्गञ्च भृगुवंश्यः शतक्रतुः श्रुतिमानेकबन्धुश्च शान्तभद्रः समञ्जसः आध्यात्मविद्यासारश्च कालभक्षो विशृङ्खलः राजेन्द्रो भूपतिर्योगी निर्मायो निर्गुणो गुणी हिरण्मयः पुराणश्च बलभद्रो जगत्प्रदः वेदवेदाङ्गपारज्ञः सर्वकर्मा महेश्वरः फलश्रुतिः एवं नाम्नां सहस्रेण तुष्टाव भृगुवंशजं श्रीरामः पूजयामास प्राणिपातपुरःसरं कोटिसूर्यप्रतीकासो जटामुकुटभूषितः वेदवेदाङ्गपारज्ञः स्वधर्मनिरतः कविः ज्वालामालावृतो धन्वी तुष्टः प्राह रघूत्तमः सर्वैश्वर्यसमायुक्तं तुभ्यं प्रणतिरघूत्तमं स्वतेजसो निर्गतं तस्मात् प्राविशद्राघवं ततः यदा विनिर्गतं तेजः ब्रह्माद्याः सकलाः सुराः चेलुश्च ब्रह्मसदनं च कम्पे च वसुन्धरा ददाह भार्गवं तेजः प्रान्ते वै शतयोजनाम् अधस्तादूर्ध्वतश्चैव हाहेति कृतवाञ्जनः तदा प्राह महायोगी प्रहसन्निव भार्गवः श्रीभार्गव उवाच मा भैष्टसैनिका रामो मत्तो भिन्नो न नामतः रूपेणा प्रतिमेनापि महदाश्चर्यमद्भुतं संस्तुत्य प्राणयाद्रामः कृताञ्जलिपुटो ब्रवीत् श्रीराम उवाच यद्रूपं भवतो लब्धं सर्वलोकभयङ्करं हितं च जगतां तेन देवानां दुःखनाशनं जनार्दन करोम्यद्य विष्णो भृगुकुलोद्भवः आशिषो देहि विप्रेन्द्र भार्गवस्तदनन्तरम् उवाचाशीर्वचो योगी राघवाय महात्मने परं प्रहर्षमापन्नो भगवान् राममब्रवीत् श्रीभार्गव उवाच धर्मे दृढत्वं युधि शत्रुघातो यशस्तथाद्यं परमं बलञ्च योगप्रियत्वं मम सन्निकर्षः सदास्तु ते राघव राघवेशः तुष्टोऽथ राघवः प्राह मया प्रोक्तं स्तवं तव यः पठेत् शृणुयाद्वापि श्रावयेद्वा द्विजोत्तमान् द्विजेष्वकोपं पितृतः प्रसादं शतं समानामुपभोगयुक्तं कुले प्रसूतिं मातृतः प्रसादं समां प्राप्तिं प्राप्नुयाच्चापि दाक्ष्यं प्रीतिं चाग्र्यां बान्धवानां निरोगं कुलं प्रसूतैः पौत्रवर्गैः समेतम् अश्वमेधसहस्रेण फलं भवति तस्य वै
घृताद्यैः स्नापयेद्रामं स्थाल्यां वै कलशे स्थितं नाम्नां सहस्रेणानेन श्रद्धया भार्गवं हरिं सोऽपि यज्ञसहस्रस्य फलं भवति वाञ्छितं पूज्यो भवति रुद्रस्य मम चापि विशेषतः तस्मान्नाम्नां सहस्रेण पूजयेद्यो जगद्गुरुं जपन्नाम्नां सहस्रं च स याति परमां गतिं श्रेयः कीर्तिर्धीर्धृतिस्तुष्टिः सन्ततिश्च निरामया अणिमा लघिमा प्राप्तिरैश्वर्याद्याश्च सिद्धयः सर्वभूतसुहृत्वं च लोके वृद्धिः परामतिः भवेत् प्रातश्च मध्याह्नं सायं च जपतो हरेः नामानि ध्यायतो राम सान्निध्यं च हरेर्भवेत् अयने विसुवे चैव जपन्त्वा लिख्य पुस्तकं दद्याद् वै यो वैष्णवेभ्यो नष्टबन्धो न जायते न भवेच्च कुले तस्य कश्चिल्लक्ष्मीविवर्जितः वरदो भार्गवस्तस्य लभते च सतां गतिम्। ॐ रामः श्रीमान् महाविष्णुर्भार्गवो जमदग्निजः तत्त्वरूपे परं ब्रह्म शाश्वतः सर्वशक्तिधृक् वरेण्यो वरदः सर्वसिद्धिदः कञ्जलोचनः राजेन्द्रश्च सदाचारो जामदग्न्यः परात्परः परमार्थैकनिरतो जितामित्रो जनार्दनः ऋषिप्रवरबन्धश्च दान्तः शत्रुविनाशनः सर्वकर्मा पवित्रश्च अदीनो दीनसाधकः अभिवाद्यो महाभीरस्तपस्वी नियमः प्रियः स्वयंभूः सर्वरूपश्च सर्वात्मा सर्वदृक्प्रभुः ईशानः सर्वदेवादिर्वरीयान् सर्वगोच्युतः सर्वज्ञः सर्ववेदादिः शरण्यः परमेश्वरः ज्ञानभाव्यो परिच्छेद्यः शुचिर्वाग्मी प्रतापवान् जितक्रोधो गुडाकेशो द्यतुर्मानरिमर्दनः रेणुकातनयः साक्षादजितोऽव्यय एव च विपुलांशो महोरस्कोतीन्द्रो वन्द्योदयानिधिः अनादिर्भगवान्निन्द्रः सर्वलोकारिमर्दनः सत्यः सत्यव्रतः सत्यसन्धः परमधार्मिकः लोकात्मा लोककृल्लोकवन्द्यः सर्वमयोनिधिः वस्योदयासुधीर्गोप्ता दक्षः सर्वैकपावनः ब्रह्मण्यो ब्रह्मचारी च ब्रह्मप्रकाशकः सुन्दरो जिनवासश्च ब्रह्मसूत्रधरः समः सौम्यो महर्षिः शान्तश्च मौञ्जी भृद्दण्डधारकः कोदण्डी सर्वजिच्छत्रदर्पः पुण्यवर्धनः कविर्ब्रह्मर्षिवर्धः कमण्डलुधरः कृति महोदारो तु लोभाभ्यो जितषड्वर्गमण्डलः कान्तः पुण्यः सुकीर्तिश्च द्विभुजश्चादिपूरुषः अकल्मषो दुराराध्यः सर्वावासः कृतागमः वीर्यवान् स्मितभासी च निवृत्तात्मा पुनर्वसुः अध्यात्मयोगकुशलः सर्वायुधविशारदः यज्ञस्वरूपे यज्ञेशो यज्ञपालः सनातनः घनश्यामः स्मृतिः शूरो जरामरणवर्जितः धीरोदान्तः स्वरूपश्च सर्वतीर्थमयो विधिः वर्णी वर्णाश्रमगुरुः सर्वजित्पुरुषोऽव्ययः शिवशिक्षापरो युक्तः परमात्मा परायणः प्रमाणरूपो दुर्गेयः पूर्णः क्रूरः क्रतुर्विभुः आनन्दोऽथ गुणश्रेष्ठोऽनन्तदृष्टिर्गुणाकरः धनुर्धरो धनुर्वेदः सच्चिदानन्दविग्रहः जनेश्वरो विनीतात्मा महाकायस्तपस्विराट् अखिलाद्यो विश्वकर्मा विनीतात्मा विशारदः अक्षरः केशवः साक्षी मरीचिः सर्वकामदः कल्याणः प्रकृतिः कल्पः सर्वेशः पुरुषोत्तमः लोकाध्यक्षो गभीरोऽथ सर्वभक्तवरप्रदः ज्योतिरानन्दरूपश्च वह्निः रक्षय आश्रमी भूर्भुवः स्वस्तपो मूर्तिरभिः परशुधृक्स्वराट् बहुश्रुतः सत्यवादी भ्राजिष्णुः सहनो बलः सुखदः कारणं भोक्ता भवबन्धविमोक्षकृत् संसारतारको नेता सर्वदुःखविमोक्षकृत् देवचूडामणिः कुन्दः सुतपा ब्रह्मवर्धनः नित्यो नियतकल्याणः शुद्धात्माथ पुरातनः दुःस्वप्ननाशनो नीतिः किरीटी स्कन्ददर्पहृत्
अर्जुनः प्राणः वीरः सहस्रभुजिद्धरिः क्षत्रियान्तकरः शूरः चितिभारकरान्तकृत् परस्वधधरो धन्वी रेणुकावाक्यतत्परः वीरः विषमो वीरः पितृवाक्यपरायणः मातृप्राणद ईशश्च धर्मतत्त्वविशारदः पितृक्रोधहरः क्रोधः सप्तजिह्वसमप्रभः स्वभावभद्रः शत्रुघ्नः स्थाणुः शम्भुश्च केशवः स्तविष्ठः स्थविरो बालः सूक्ष्मो लक्ष्यद्युतिर्महान् ब्रह्मचारी विनीतात्मा रुद्राक्षवलयः सुधीः अक्षकर्णः सहस्रांशुर्दीप्तः कैवल्यतत्परः आदित्यः कालरुद्रश्च कालचक्रप्रवर्तकः कवची कुण्डली खड्गी चक्री भीमपराक्रमः मृत्युञ्जयो वीरसिंहो जगदात्मा जगद्गुरुः अमृत्युर्जन्मरहितः कालज्ञानी महापटुः निष्कलङ्को गुणग्रामो निर्विण्डः स्मररूपधृक् अनिर्वेद्यः सतावर्तो दण्डो दमयिता दमः प्रधानस्तारको धीमास्तपस्वी भूतसारथिः अहः संवत्सरो योगी संवत्सरकरो द्विजः शाश्वतो लोकनाथश्च साखी दण्डी बलीजटी कालयोगी महानन्दः तिग्ममन्युः सुवर्चसः अमर्षणो मर्षणात्मा प्रशान्तात्मा हुतासनः सर्वावासाः सर्वचारी सर्वाधारो विरोचनः हैमो हेमकरो धर्मो दुर्वासा वासवो यमः उग्रतेजा महातेजा जयो विजयः कालजित् सहस्रहस्तो विजयो दुर्धरो यज्ञभागभुक् अग्निर्ज्वाली महाज्वालस्त्वति धूमो हुतो हविः स्वस्तिदः स्वस्तिभागश्च महान् भर्गः परो युवा महत्पादो महाहस्तो बृहत्कायो महायशाः महाकटिर्महाग्रीवो महाबाहुर्महाकरः महानासो महाकम्बुर्महामायः पयोनिधिः महावक्षा महौजाश्च महाकेशो महाजनः महामूर्धा महामात्रो महाकर्णो महाहनुः वृक्षाकरो महाकेतुर्महादश्रो महामुखः एकवीरो महावीरो वसुधः कालपूजितः महामेघनिनादी च महाघोषो महाद्युतिः शैवः शैवागमाचारी हैहयानां कुलान्तकः सर्वगुह्यमयो वज्री बहुलः कर्मसाधनः कामी कपिः कामपालः कामदेवः कृतागमः पञ्चविंशतितत्त्वज्ञः सर्वज्ञः सर्वगोचरः लोकनेता महानादः कालयोगी महाबलः असंख्येयो प्रमेयात्मा वीर्यकृद्वीर्यकोविदः वेदवेद्यो वियद्गोप्ता सर्वामरमुनीश्वरः सुरेशः शरणं शर्म शब्दब्रह्मसताङ्गतिः निर्लेपो निष्प्रपञ्चात्मा निर्व्यग्रो व्यग्रनाशनः शुद्धः पूतः शिवारम्भः सहस्रभुजजिद्धरिः निरवध्यपदोपायः सिद्धिदः सिद्धिसाधनः चतुर्भुजो महादेवो व्यूढो रस्को जनेश्वरः द्युमणिस्तरणिर्धन्यः कार्तवीर्यबलापः लक्ष्मणाग्रश्च वन्द्यश्च नरो नारायणः प्रियः एकज्योतिर्निरातङ्को मत्स्यरूपी जनप्रियः सुप्रीतः सुमुखः सूक्ष्मः कूर्मो वाराहकस्तथा व्यापको नारसिंहश्च बलिजन्मधुसूदनः अपराजितः सर्वसहो भूषणो भूतवाहनः निवृत्तः संवृतः शिल्पी शूद्रः नित्यसुन्दरः स्तव्यः स्तवप्रियः स्तोता व्यासमूर्तिरनाकुलः प्रशान्तबुद्धिरच्छुद्रः सर्वसत्त्वावलम्बनः परमार्थगुरुर्देवो माली संसारसारथिः रसोरसज्ञः सारज्ञः कङ्कणीकृतवासुकिः कृष्णः कृष्णस्तुतो धीरो मायातीतो विमत्सरः महेश्वरो महीभर्ता साकल्यः सर्वरीपतिः तटस्थः कर्णदीक्षादः सुराध्यक्षः सुरारिः ध्येयोग्रधुर्यो धात्रीशो रुचिस्त्रिभुवनेश्वरः कर्माध्यक्षो निरालम्बः सर्वकाम्यः फलप्रदः अव्यक्तलक्षणो व्यक्तो व्यक्ताव्यक्तो विशाम्पतिः त्रिलोकात्मा त्रिलोकेशो जगन्नाथो जनेश्वरः ब्रह्मा हंसश्च रुद्रश्च स्रष्टा हर्ता चतुर्मुखः निर्मदो निरहङ्कारो भृगुवंशोद्भवः शुभः वेदाविधाता द्रुहिणो देवज्ञो देवचिन्तनः कैलासशिखरावासी ब्राह्मणो ब्राह्मणप्रियः
अर्थोऽनर्थो महाकोशो ज्येष्ठा श्रेष्ठा शुभाकृतिः बाणारिर्दमनो यज्वा स्निग्धप्रगतिरग्नियः वरशीलो वरगुणः सत्यकीर्तिः कृपाकरः सत्त्ववान् सात्विको धर्मी बुद्धः कल्की सदाश्रयः दर्पणो दर्पः दर्पातीतो दृप्तः प्रवर्तकः अमृतांशोऽमृतवपुर्वाङ्मयः सदसन्मयः निधानगर्भो भूषायी कपिलो विश्वभोजनः प्रभविष्णुर्ग्रसिष्णुश्च चतुर्वर्गफलप्रदः नारसिंहो महाभीमः सर्वः कलिपावनः उग्रः पशुपतिर्भर्गो वैद्यः केशिनिषूदनः गोविन्दो गोपतिर्गोप्ता गोपालो गोपवल्लभः भूतावासो गुहावासः सत्यवासः श्रुतागमः निष्कण्टकः सहस्रार्चिः स्निग्धः प्रकृतिदक्षिणः अकम्पितो गुणग्राही सुप्रीतः प्रीतिवर्धनः पद्मगर्भो महागर्भो वज्रगर्भो जलोद्भवः गभस्तिर्ब्रह्मकृद्ब्रह्म राजराजः स्वयंभुवः सेनानीरग्रणी साधुर्बलस्तालीकरो महान् पृथिवीवायुरापश्च तेजः खं बहुलोचनः सहस्रमूर्धा देवेन्द्रः सर्वगुह्यमयो गुरुः अविनाशी सुखारामस्त्रिलोकी प्राणधारकः निद्रारूपं च मातन्द्रा धृतिर्मेधा स्वधा हविः होता नेता शिवस्त्राता सप्तजिह्वो विशुद्धपात् स्वाहा हव्यश्च कव्यश्च सतघ्नि सतपासधृक् आरोहश्च निरोहश्च तीर्थः तीर्थकरो हरः चराचरात्मा सूक्ष्मस्तु विवस्वान् सवितामृतं तुष्टिः पुष्टिः कलाकाष्ठा मासः पक्षस्तु वासरः ऋतुर्युगादिकालस्तु लिङ्गमात्माथ शाश्वतः चिरञ्जीवी प्रसन्नात्मा नकुलः प्राणधारकः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं मुक्तिर्लक्ष्मीस्तथा भुक्तिर्विरजा विरजाम्बरः विश्वक्षेत्रं सदा बीजं पुण्यश्रवणकीर्तनः भिक्षुर्भक्ष्यं गृहं दारा यजमानश्च याचकः पक्षी च पक्षवाहश्च मनोवेगो निशाचरः गजः दैत्यः नाकः पुरुहूतः पुरुष्टुतः बान्धवो बन्धुवर्गश्च पिता माता सखा सुतः गायत्री वल्लभः प्रांशुर्मान्धाता भूतभावनः सिद्धार्थकारी सर्वार्थच्छन्दो व्याकरणश्रुतिः स्मृतिर्गाथोपशान्तश्च पुराणः प्राणचञ्चुरः वामनश्च जगत्कालः सुकृतश्च युगाधिपः उद्गीतः प्रणवो भानुस्कन्दो वैश्रवणस्तथा अन्तरात्मा हृषीकेशः पद्मनाभः स्तुतिप्रियः परस्वधायुधः साखी सिंहगः सिंहवाहनः सिंहनादः सिंहदष्ट्रो नगो मन्दरधृक्सरः सह्याचलनिवासी च महेन्द्रकृतसंश्रयः मनोबुद्धिरहङ्कारः कमलानन्दवर्धनः सनातनतमः स्रग्वी गदी सङ्खीरथाङ्गभृत् निरीहो निर्विकल्पश्च समर्थो नर्धनासनः अकायो भक्तकायश्च माधवोऽथ सुरार्चितः योद्धा जेता महावीर्यः शङ्करः सन्ततः स्तुतः विश्वेश्वरो विश्वमूर्तिर्विश्वरामोऽथ विश्वकृत् आजानुबाहुः सुलभः परं ज्योतिः सनातनः वैकुण्ठः पुण्डरीकाक्षः सर्वभूताशयस्थितः सहस्रशिरसा पुरुषः सहस्राक्षः सहस्रपात् ऊर्ध्वरेता ऊर्ध्वलिङ्गः प्रवरो वरदो वरः उन्मत्तवेशः प्रच्छन्नः सप्तद्वीपमहीप्रदः द्विजधर्मप्रतिष्ठात्मा वेदात्मा वेदकृच्छ्रयः नित्यः सम्पूर्णकामश्च सर्वज्ञः कुशलागमः कृपापेयो स जलधिर्धाता कर्ता परात्परः अचलो निर्मलस्तृप्तः स्वे महिम्नि प्रतिष्ठितः असहायः सहायश्च जगद्धेतुरकारणः मोक्षदः कीर्तिदश्चैव प्रेरकः कीर्तिनायकः अधर्मशत्रुरक्षोभ्यो वामदेवो महाबलः विश्ववीर्यो महावीर्यो श्रीनिवासः सताङ्गतिः स्वर्णवर्णो वराङ्गश्च सद्योगी च द्विजोत्तमः नक्षत्रमालीसुरभिर्विमलो विश्वपावनः वसन्तो माधवो ग्रीष्मो नभस्यो बीजवाहनः निधागस्तपनो मेघो नभो योनिः पराशरः सुखानिलः सुनिष्पन्नः शिशिरो नरवाहनः श्रीगर्भः कारणं जप्यो दुर्गः सत्यपराक्रमः आत्मभूनिरुद्धश्च दत्तात्रेयस्त्रिविक्रमः
जमदग्निर्बलनिधिः पुलस्त्यः पुलहोङ्गिराः वर्णी वर्णगुरुश्चण्डः कल्पवृक्षः कलाधरः महेन्द्रो दुर्भरः सिद्धो योगाचार्यो बृहस्पतिः निराकारो विशुद्धात्मा व्याधिहर्ता निरामयः अमोघो निष्ठमथनो मुकुन्दो विगतज्वरः स्वयं ज्योतिर्गुरुतमः सुप्रसादो चलस्तथा चन्द्रः सूर्यः शनिः केतुर्भूमिजः सोमनन्दनः भृगुर्महातपा दीर्घतपाः सिद्धो महागुरुः मन्त्री मन्त्रयिता मन्त्रो माग्मी वसुमना स्थिरः आद्रिरदृश्ययो शम्भुर्माङ्गल्यो मङ्गलो व्रतः जयस्तम्भो जगस्तम्भो बहुरूपो गुणोत्तमः सर्वदेवमयो चिन्त्यो देवतात्मा विरूपधृक् चतुर्वेदश्चतुर्भावश्चतुरश्चतुर्पतिः आद्यन्तशून्यो वैकुण्ठः कर्मसाक्षी फलप्रदः दृढायुधः स्कन्दगुरुः परमेष्ठिपरायणः कुबेरबन्धुः श्रीकण्ठो देवेशः सूर्यतापनः अलुब्धः सर्वशास्त्रज्ञः शास्त्रार्थः परमः पुमान् अग्नास्यः पृथिवीपादो द्युर्मूर्धा दिक्श्रुतिः परः सोमान्तः कर्णो ब्रह्ममुखः छत्रभुजस्तथा वैश्योरुः शूद्रपादस्तु नदी सर्वाङ्गसन्धिकः जीमूतकेशोऽब्धिकुच्छिस्तु वैकुण्ठो विष्टरस्रवाः क्षेत्रज्ञः तमसः पारि भृगुवंशोद्भवो वनिः आत्मयोनिरैणुकेयो महादेवो गुरुः सुरः एको नैकोऽक्षरः श्रीशा श्रीपतिर्दुःखभेषजं ऋषिकेशोऽथ भगवान् सर्वात्मा विश्वपावनः विश्वकर्मा पवर्गोऽथ लम्बोदरशरीरधृक् अक्रोधो द्रोहमोहश्च सर्वतोऽनन्तदृक्तथा कैवल्यदीपः कैवल्यः साक्षी चेताः विभावसुः एकवीरात्मजो भद्रो भद्रः कैटभार्दनः विबुधोऽग्रवरः श्रेष्ठः सर्वदेवोत्तमोत्तमः शिवध्यानरतो दिव्यो नित्ययोगी जितेन्द्रियः कर्मसत्यमृतं चैव भक्तानुग्रहकृद्धरिः सर्गस्थित्यन्तकृद्रामो विद्याराशिर्गुरुत्तमः रेणुकाप्राणलिङ्गञ्च भृगुवंश्यः शतक्रतुः श्रुतिमानेकबन्धुश्च शान्तभद्रः समञ्जसः आध्यात्मविद्यासारश्च कालभक्षो विशृङ्खलः राजेन्द्रो भूपतिर्योगी निर्मायो निर्गुणो गुणी हिरण्मयः पुराणश्च बलभद्रो जगत्प्रदः वेदवेदाङ्गपारज्ञः सर्वकर्मा महेश्वरः फलश्रुतिः एवं नाम्नां सहस्रेण तुष्टाव भृगुवंशजं श्रीरामः पूजयामास प्राणिपातपुरःसरं कोटिसूर्यप्रतीकासो जटामुकुटभूषितः वेदवेदाङ्गपारज्ञः स्वधर्मनिरतः कविः ज्वालामालावृतो धन्वी तुष्टः प्राह रघूत्तमः सर्वैश्वर्यसमायुक्तं तुभ्यं प्रणतिरघूत्तमं स्वतेजसो निर्गतं तस्मात् प्राविशद्राघवं ततः यदा विनिर्गतं तेजः ब्रह्माद्याः सकलाः सुराः चेलुश्च ब्रह्मसदनं च कम्पे च वसुन्धरा ददाह भार्गवं तेजः प्रान्ते वै शतयोजनाम् अधस्तादूर्ध्वतश्चैव हाहेति कृतवान् जनः तदा प्राह महायोगी प्रहसन्निव भार्गवः श्रीभार्गव उवाच मा भैष्टसैनिका रामो मत्तो भिन्नो न नामतः रूपेणा प्रतिमेनापि महदाश्चर्यमद्भुतं संस्तुत्य प्राणयाद्रामः कृताञ्जलिपुटो ब्रवीत् श्रीराम उवाच यद्रूपं भवतो लब्धं सर्वलोकभयङ्करं हितं च जगतां तेन देवानां दुःखनाशनं जनार्दन करोम्यद्य विष्णो भृगुकुलोद्भवः आशिषो देहि विप्रेन्द्र भार्गवस्तदनन्तरम् उवाचाशीर्वचो योगी राघवाय महात्मने परं प्रहर्षमापन्नो भगवान् राममब्रवीत् श्रीभार्गव उवाच धर्मे दृढत्वं युधि शत्रुघातो यशस्तथाद्यं परमं बलञ्च योगप्रियत्वं मम सन्निकर्षः सदास्तु ते राघव राघवेशः तुष्टोऽथ राघवः प्राह मया प्रोक्तं स्तवं तव यः पठेत् शृणुयाद्वापि श्रावयेद्वा द्विजोत्तमान्
द्विजेष्वकोपं पितृतः प्रसादं शतं समानामुपभोगयुक्तं कुले प्रसूतिं मातृतः प्रसादं समां प्राप्तिं प्राप्नुयाच्चापि दाक्ष्यं प्रीतिं चाग्र्यां बान्धवानां निरोगं कुलं प्रसूतैः पौत्रवर्गैः समेतम् अश्वमेधसहस्रेण फलं भवति तस्य वै घृताद्यैः स्नापयेद्रामं स्थाल्यां वै कलशे स्थितं नाम्नां सहस्रेणानेन श्रद्धया भार्गवं हरिं सोऽपि यज्ञसहस्रस्य फलं भवति वाञ्छितं पूज्यो भवति रुद्रस्य मम चापि विशेषतः तस्मान्नाम्नां सहस्रेण पूजयेद्यो जगद्गुरुं जपन्नाम्नां सहस्रं च स याति परमां गतिं श्रेयः कीर्तिर्धीर्धृतिस्तुष्टिः सन्ततिश्च निरामया अणिमा लघिमा प्राप्तिरैश्वर्याद्याश्च सिद्धयः सर्वभूतसुहृत्वं च लोके वृद्धिः परामतिः भवेत् प्रातश्च मध्याह्नं सायं च जपतो हरेः नामानि ध्यायतो राम सान्निध्यं च हरेर्भवेत् अयने विसुवे चैव जपन्त्वा लिख्य पुस्तकं दद्याद् वै यो वैष्णवेभ्यो नष्टबन्धो न जायते न भवेच्च कुले तस्य कश्चिल्लक्ष्मीविवर्जितः वरदो भार्गवस्तस्य लभते च सतां गतिम् ॐ रामः श्रीमान् महाविष्णुर्भार्गवो जमदग्निजः तत्त्वरूपे परं ब्रह्म शाश्वतः सर्वशक्तिधृक् वरेण्यो वरदः सर्वसिद्धिदः कञ्जलोचनः राजेन्द्रश्च सदाचारो जामदग्न्यः परात्परः परमार्थैकनिरतो जितामित्रो जनार्दनः ऋषिप्रवरबन्धश्च दान्तः शत्रुविनाशनः सर्वकर्मा पवित्रश्च अदीनो दीनसाधकः अभिवाद्यो महाभीरस्तपस्वी नियमः प्रियः स्वयंभूः सर्वरूपश्च सर्वात्मा सर्वदृक्प्रभुः ईशानः सर्वदेवादिर्वरीयान् सर्वगोच्युतः सर्वज्ञः सर्ववेदादिः शरण्यः परमेश्वरः ज्ञानभाव्यो परिच्छेद्यः शुचिर्वाग्मी प्रतापवान् जितक्रोधो गुडाकेशो द्युतिर्मानरिमर्दनः रेणुकातनयः साक्षादजितोऽव्यय एव च विपुलांशो महोरस्कोतीन्द्रो वन्द्योदयानिधिः अनादिर्भगवान्निन्द्रः सर्वलोकारिमर्दनः सत्यः सत्यव्रतः सत्यसन्धः परमधार्मिकः लोकात्मा लोककृल्लोकवन्द्यः सर्वमयोनिधिः वस्योदयासुधीर्गोप्ता दक्षः सर्वैकपावनः ब्रह्मण्यो ब्रह्मचारी च ब्रह्मप्रकाशकः सुन्दरो जिनवासश्च ब्रह्मसूत्रधरः समः सौम्यो महर्षिः शान्तश्च मौञ्जी भृद्दण्डधारकः कोदण्डी सर्वजिच्छत्रदर्पः पुण्यवर्धनः कविर्ब्रह्मर्षिवर्धः कमण्डलुधरः कृति महोदारो तुलोभाव्यो जितषड्वर्गमण्डलः कान्तः पुण्यः सुकीर्तिश्च द्विभुजश्चादिपूरुषः अकल्मषो दुराराध्यः सर्वावासः कृतागमः वीर्यवान् स्मितभासी च निवृत्तात्मा पुनर्वसुः अध्यात्मयोगकुशलः सर्वायुधविशारदः यज्ञस्वरूपे यज्ञेशो यज्ञपालः सनातनः घनश्यामः स्मृतिः शूरो जरामरणवर्जितः धीरोदान्तः स्वरूपश्च सर्वतीर्थमयो विधिः वर्णी वर्णाश्रमगुरुः सर्वजित्पुरुषोऽव्ययः शिवशिक्षापरो युक्तः परमात्मा परायणः प्रमाणरूपो दुर्गेयः पूर्णः क्रूरः क्रतुर्विभुः आनन्दोऽथ गुणश्रेष्ठोऽनन्तदृष्टिर्गुणाकरः धनुर्धरो धनुर्वेदः सच्चिदानन्दविग्रहः जनेश्वरो विनीतात्मा महाकायस्तपस्विराट् अखिलाद्यो विश्वकर्मा विनीतात्मा विशारदः अक्षरः केशवः साक्षी मरीचिः सर्वकामदः कल्याणः प्रकृतिः कल्पः सर्वेशः पुरुषोत्तमः लोकाध्यक्षो गभीरोऽथ सर्वभक्तवरप्रदः ज्योतिरानन्दरूपश्च वह्निरक्षय आश्रमी
भूर्भुवः स्वस्तपो मूर्तिरभिः परशुधृक्स्वराट् बहुश्रुतः सत्यवादी भ्राजिष्णुः सह नो बलः सुखदः कारणं भोक्ता भवबन्धविमोक्षकृत् संसारतारको नेता सर्वदुःखविमोक्षकृत् देवचूडामणिः कुन्दः सुतपा ब्रह्मवर्धनः नित्यो नियतकल्याणः शुद्धात्माथ पुरातनः दुःस्वप्ननाशनो नीतिः किरीटी स्कन्ददर्पहृत् अर्जुनः प्राणः वीरः सहस्रभुजिद्धरिः क्षत्रियान्तकरः शूरः क्षितिभारकरान्तकृत् परस्वधधरो धन्वी रेणुकावाक्यतत्परः वीरः विषमो वीरः पितृवाक्यपरायणः मातृप्राणद ईशश्च धर्मतत्त्वविशारदः पितृक्रोधहरः क्रोधः सप्तजिह्वसमप्रभः स्वभावभद्रः शत्रुघ्नः स्थाणुः शम्भुश्च केशवः स्तविष्ठः स्थविरो बालः सूक्ष्मो लक्ष्यद्युतिर्महान् ब्रह्मचारी विनीतात्मा रुद्राक्षवलयः सुधीः अक्षकर्णः सहस्रांशुर्दीप्तः कैवल्यतत्परः आदित्यः कालरुद्रश्च कालचक्रप्रवर्तकः कवची कुण्डली खड्गी चक्री भीमपराक्रमः मृत्युञ्जयो वीरसिंहो जगदात्मा जगद्गुरुः अमृत्युर्जन्मरहितः कालज्ञानी महापटुः निष्कलङ्को गुणग्रामो निर्विण्डः स्मररूपधृक् अनिर्वेद्यः सतावर्तो दण्डो दमयिता दमः प्रधानस्तारको धीमास्तपस्वी भूतसारथिः अहः संवत्सरो योगी संवत्सरकरो द्विजः शाश्वतो लोकनाथश्च साखी दण्डी बलीजटी कालयोगी महानन्दः तिग्ममन्युः सुवर्चसः अमर्षणो मर्षणात्मा प्रशान्तात्मा हुतासनः सर्वावासाः सर्वचारी सर्वाधारो विरोचनः हैमो हेमकरो धर्मो दुर्वासा वासवो यमः उग्रतेजा महातेजा जयो विजयः कालजित् सहस्रहस्तो विजयो दुर्धरो यज्ञभागभुक् अग्निर्ज्वाली महाज्वालस्त्वति धूमो हुतो हविः स्वस्तिदः स्वस्तिभागश्च महान् भर्गः परो युवा महत्पादो महाहस्तो बृहत्कायो महायशाः महाकटिर्महाग्रीवो महाबाहुर्महाकरः महानासो महाकम्बुर्महामायः पयोनिधिः महावक्षा महौजाश्च महाकेशो महाजनः महामूर्धा महामात्रो महाकर्णो महाहनुः वृक्षाकरो महाकेतुर्महादश्रो महामुखः एकवीरो महावीरो वसुधः कालपूजितः महामेघनिनादी च महाघोषो महाद्युतिः शैवः शैवागमाचारी हैहयानां कुलान्तकः सर्वगुह्यमयो वज्री बहुलः कर्मसाधनः कामी कपिः कामपालः कामदेवः कृतागमः पञ्चविंशतितत्त्वज्ञः सर्वज्ञः सर्वगोचरः लोकनेता महानादः कालयोगी महाबलः असङ्ख्येयो प्रमेयात्मा वीर्यकृद्वीर्यकोविदः वेदवेद्यो वियद्गोप्ता सर्वामरमुनीश्वरः सुरेशः शरणं शर्म शब्दब्रह्मशताङ्गतिः निर्लेपो निष्प्रपञ्चात्मा निर्व्यग्रो व्यग्रनाशनः शुद्धः पूतः शिवारम्भः सहस्रभुजजिद्धरिः निरवध्यपदोपायः सिद्धिदः सिद्धिसाधनः चतुर्भुजो महादेवो व्यूढो रस्को जनेश्वरः द्युमणिस्तरणिर्धन्यः कार्तवीर्यबलापः लक्ष्मणाग्रश्च वन्द्यश्च नरो नारायणः प्रियः एकज्योतिर्निरातङ्को मत्स्यरूपी जनप्रियः सुप्रीतः सुमुखः सूक्ष्मः कूर्मो वाराहकस्तथा व्यापको नारसिंहश्च बलिजिन्मधुसूदनः अपराजितः सर्वसहो भूषणो भूतवाहनः निवृत्तः संवृतः शिल्पी शूद्रः नित्यसुन्दरः स्तव्यः स्तवप्रियः स्तोता व्यासमूर्तिरनाकुलः प्रशान्तबुद्धिरच्छुद्रः सर्वसत्त्वावलम्बनः परमार्थगुरुर्देवो माली संसारसारथिः रसोरसज्ञः सारज्ञः कङ्कणीकृतवासुकिः कृष्णः कृष्णस्तुतो धीरो मायातीतो विमत्सरः महेश्वरो महीभर्ता साकल्यः सर्वरीपतिः तटस्थः कर्णदीक्षादः सुराध्यक्षः सुरारिः ध्येयोग्रधुर्यो धात्रीशो रुचिस्त्रिभुवनेश्वरः कर्माध्यक्षो निरालम्बः सर्वकाम्यः फलप्रदः
अव्यक्तलक्षणो व्यक्तो व्यक्ताव्यक्तो विशाम्पतिः त्रिलोकात्मा त्रिलोकेशो जगन्नाथो जनेश्वरः ब्रह्मा हंसश्च रुद्रश्च स्रष्टा हर्ता चतुर्मुखः निर्मदो निरहङ्कारो भृगुवंशोद्भवः शुभः वेदाविधाता द्रुहिणो देवज्ञो देवचिन्तनः कैलासशिखरावासी ब्राह्मणो ब्राह्मणप्रियः अर्थोऽनर्थो महाकोशो ज्येष्ठः श्रेष्ठः शुभाकृतिः बाणारिर्दमनो यज्वा स्निग्धप्रगतिरग्नियः वरशीलो वरगुणः सत्यकीर्तिः कृपाकरः सत्त्ववान् सात्विको धर्मी बुद्धः कल्की सदाश्रयः दर्पणो दर्पः दर्पातीतो दृप्तः प्रवर्तकः अमृतांशोऽमृतवपुर्वाङ्मयः सदसन्मयः निधानगर्भो भूषायी कपिलो विश्वभोजनः प्रभविष्णुर्ग्रसिष्णुश्च चतुर्वर्गफलप्रदः नारसिंहो महाभीमः सर्वः कलिपावनः उग्रः पशुपतिर्भर्गो वैद्यः केशिनिसूदनः गोविन्दो गोपतिर्गोप्ता गोपालो गोपवल्लभः भूतावासो गुहावासः सत्यवासः श्रुतागमः निष्कण्टकः सहस्रार्चिः स्निग्धः प्रगतिदक्षिणः अकम्पितो गुणग्राही सुप्रीतः प्रीतिवर्धनः पद्मगर्भो महागर्भो वज्रगर्भो जलोद्भवः गभस्तिर्ब्रह्मकृद्ब्रह्म राजराजः स्वयंभुवः सेनानीरग्रणी साधुर्बलस्तालीकरो महान् पृथिवी वायुरापश्चातेजः खं बहुलोचनः सहस्रमूर्धा देवेन्द्रः सर्वगुह्यमयो गुरुः अविनाशी सुखारामस्त्रिलोकी प्राणधारकः निद्रारूपं च मातन्द्रा धृतिर्मेधा स्वधा हविः होता नेता शिवस्त्राता सप्तजिह्वो विशुद्धपात् स्वाहा हव्यश्च कव्यश्च सतघ्नि सतपासधृक् आरोहश्च निरोहश्च तीर्थः तीर्थकरो हरः चराचरात्मा सूक्ष्मस्तु बिभस्वान् सवितामृतं तुष्टिः पुष्टिः कलाकाष्ठा मासः पक्षस्तु वासरः ऋतुर्युगादिकालस्तु लिङ्गमात्माथ शाश्वतः चिरञ्जीवी प्रसन्नात्मा नकुलः प्राणधारकः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं मुक्तिर्लक्ष्मीस्तथा भुक्तिर्विरजा विरजाम्बरः विश्वक्षेत्रं सदा बीजं पुण्यश्रवणकीर्तनः भिक्षुर्भक्ष्यं गृहं दारा यजमानश्च याचकः पक्षी च पक्षवाहश्च मनोवेगो निशाचरः गजः दैत्यः नाकः पुरुहूतः पुरुष्टुतः बान्धवो बन्धुवर्गश्च पिता माता सखा सुतः गायत्री वल्लभः प्रांशुर्मान्धाता भूतभावनः सिद्धार्थकारी सर्वार्थश्छन्दो व्याकरणश्रुतिः स्मृतिर्गाथोपशान्तश्च पुराणः प्राणचञ्चुरः वामनश्च जगत्कालः सुकृतश्च युगाधिपः उद्गीतः प्रणवो भानुः स्कन्दो वैश्रवणस्तथा अन्तरात्मा हृषीकेशः पद्मनाभः स्तुतिप्रियः परस्वधायुधः साखी सिंहगः सिंहवाहनः सिंहनादः सिंहदष्ट्रो नगो मन्दरधृक्सरः सह्याचलनिवासी च महेन्द्रकृतसंश्रयः मनोबुद्धिरहङ्कारः कमलानन्दवर्धनः सनातनतमः स्रग्वी गदी सङ्खीरथाङ्गभृत् निरीहो निर्विकल्पश्च समर्थो नर्धनासनः अकायो भक्तकायश्च माधवोऽथ सुरार्चितः योद्धा जेता महावीर्यः शङ्करः सन्ततः स्तुतः विश्वेश्वरो विश्वमूर्तिर्विश्वरामोऽथ विश्वकृत् आजानुबाहुः सुलभः परं ज्योतिः सनातनः वैकुण्ठः पुण्डरीकाक्षः सर्वभूताशयस्थितः सहस्रशिरसा पुरुषः सहस्राक्षः सहस्रपात् ऊर्ध्वरेता ऊर्ध्वलिङ्गः प्रवरो वरदो वरः उन्मत्तवेशः प्रच्छन्नः सप्तद्वीपमहीप्रदः द्विजधर्मप्रतिष्ठात्मा वेदात्मा वेदकृच्छ्रयः नित्यः सम्पूर्णकामश्च सर्वज्ञः कुशलागमः कृपापेयो स जलधिर्धाता कर्ता परात्परः अचलो निर्मलस्तृप्तः स्वे महिम्नि प्रतिष्ठितः असहायः सहायश्च जगद्धेतुरकारणः मोक्षदः कीर्तिदश्चैव प्रेरकः कीर्तिनायकः अधर्मशत्रुरक्षोभ्यो वामदेवो महाबलः विश्ववीर्यो महावीर्यो श्रीनिवासः सताङ्गतिः स्वर्णवर्णो वराङ्गश्च सद्योगी च द्विजोत्तमः
नक्षत्रमालीसुरभिर्विमलो विश्वपावनः वसन्तो माधवो ग्रीष्मो नभस्यो बीजवाहनः निधागस्तपनो मेघो नभो योनिः पराशरः सुखानिलः सुनिष्पन्नः शिशिरो नरवाहनः श्रीगर्भः कारणं जप्यो दुर्गः सत्यपराक्रमः आत्मभूनिरुद्धश्च दत्तात्रेयस्त्रिविक्रमः जमदग्निर्बलनिधिः पुलस्त्यः पुलहोङ्गिराः वर्णिवर्णगुरुश्चण्डः कल्पवृक्षः कलाधरः महेन्द्रो दुर्भरः सिद्धो योगाचार्यो बृहस्पतिः निराकारो विशुद्धात्मा व्याधिहर्ता निरामयः अमोघो निष्ठमथनो मुकुन्दो विगतज्वरः स्वयं ज्योतिर्गुरुतमः सुप्रसादो चलस्तथा चन्द्रः सूर्यः शनिः केतुर्भूमिजः सोमनन्दनः भृगुर्महातपा दीर्घतपाः सिद्धो महागुरुः मन्त्री मन्त्रयिता मन्त्रो माग्मी वसुमना स्थिरः अद्रिरदृश्ययो शम्भुर्माङ्गल्यो मङ्गलो व्रतः जयस्तम्भो जगस्तम्भो बहुरूपो गुणोत्तमः सर्वदेवमयो चिन्त्यो देवतात्मा विरूपधृक् चतुर्वेदश्चतुर्भावश्चतुरश्चतुर्पतिः आद्यन्तशून्यो वैकुण्ठः कर्मसाक्षी फलप्रदः दृढायुधः स्कन्दगुरुः परमेष्ठिपरायणः कुबेरबन्धुः श्रीकण्ठो देवेशः सूर्यतापनः अलुब्धः सर्वशास्त्रज्ञः शास्त्रार्थः परमः पुमान् अग्नास्यः पृथिवीपादो द्युर्मूर्धादिक्श्रुतिः परः सोमान्तः करणो ब्रह्ममुखः छत्रभुजस्तथा वैश्योरुः शूद्रपादस्तु नदी सर्वाङ्गसन्धिकः जीमूतकेशोऽब्धिकुच्छिस्तु वैकुण्ठो विष्टरस्रवाः क्षेत्रज्ञः तमसः पारि भृगुवंशोद्भवो वनिः आत्मयोनिरैणुकेयो महादेवो गुरुः सुरः एको नैकोऽक्षरः श्रीशः श्रीपतिर्दुःखभेषजं ऋषिकेशोऽथ भगवान् सर्वात्मा विश्वपावनः विश्वकर्मा पवर्गोऽथ लम्बोदरशरीरधृक् अक्रोधो द्रोहमोहश्च सर्वतोऽनन्तदृक्तथा कैवल्यदीपः कैवल्यः साक्षी चेताः विभावसुः एकवीरात्मजो भद्रो भद्रः कैटभार्दनः विबुधोऽग्रवरः श्रेष्ठः सर्वदेवोत्तमोत्तमः शिवध्यानरतो दिव्यो नित्ययोगी जितेन्द्रियः कर्मसत्यमृतं चैव भक्तानुग्रहकृद्धरिः सर्गस्थित्यन्तकृद्रामो विद्याराशिर्गुरुत्तमः रेणुकाप्राणलिङ्गञ्च भृगुवंश्यः शतक्रतुः श्रुतिमानेकबन्धुश्च शान्तभद्रः समञ्जसः आध्यात्मविद्यासारश्च कालभक्षो विशृङ्खलः राजेन्द्रो भूपतिर्योगी निर्मायो निर्गुणो गुणी हिरण्मयः पुराणश्च बलभद्रो जगत्प्रदः वेदवेदाङ्गपारज्ञः सर्वकर्मा महेश्वरः फलश्रुतिः एवं नाम्नां सहस्रेण तुष्टाव भृगुवंशजं श्रीरामः पूजयामास प्राणिपातपुरःसरं कोटिसूर्यप्रतीकासो जटामुकुटभूषितः वेदवेदाङ्गपारज्ञः स्वधर्मनिरतः कविः ज्वालामालावृतो धन्वी तुष्टः प्राहरघूत्तमः सर्वैश्वर्यसमायुक्तं तुभ्यं प्रणतिरघूत्तमं स्वतेजसो निर्गतं तस्मात् प्राविशद्राघवं ततः यदा विनिर्गतं तेजः ब्रह्माद्याः सकलाः सुराः चेलुश्च ब्रह्मसदनं च कम्पे च वसुन्धरा ददाह भार्गवं तेजः प्रान्ते वै शतयोजनाम् अधस्तादूर्ध्वतश्चैव हाहेति कृतवाञ्जनः तदा प्राह महायोगी प्रहसन्निव भार्गवः श्रीभार्गव उवाच मा भैष्टसैनिका रामो मत्तो भिन्नो न नामतः रूपेणा प्रतिमेनापि महदाश्चर्यमद्भुतं संस्तुत्य प्राणयाद्रामः कृताञ्जलिपुटो ब्रवीत् श्रीराम उवाच यद्रूपं भवतो लब्धं सर्वलोकभयङ्करं हितं च जगतां तेन देवानां दुःखनाशनं जनार्दन करोम्यद्य विष्णो भृगुकुलोद्भवः आशिषो देहि विप्रेन्द्र भार्गवस्तदनन्तरम् उवाचाशीर्वचो योगी राघवाय महात्मने परं प्रहर्षमापन्नो भगवान् राममब्रवीत् श्रीभार्गव उवाच
धर्मे दृढत्वं युधि शत्रुघातो यशस्तथाद्यं परमं बलञ्च योगप्रियत्वं मम सन्निकर्षः सदास्तु ते राघव राघवेशः। तुष्टोऽथ राघवः प्राह मया प्रोक्तं स्तवं तव यः पठेत् शृणुयाद्वापि श्रावयेद्वा द्विजोत्तमान्। द्विजेष्वकोपं पितृतः प्रसादं शतं समानामुपभोगयुक्तं कुले प्रसूतिं मातृतः प्रसादं समां प्राप्तिं प्राप्नुयाच्चापि दाक्ष्यं प्रीतिं चाग्र्यां बान्धवानां निरोगं कुलं प्रसूतैः पौत्रवर्गैः समेतम्। अश्वमेधसहस्रेण फलं भवति तस्य वै घृताद्यैः स्नापयेद्रामं स्थाल्यां वै कलशे स्थितं। नाम्नां सहस्रेणानेन श्रद्धया भार्गवं हरिं सोऽपि यज्ञसहस्रस्य फलं भवति वाञ्छितं। पूज्यो भवति रुद्रस्य मम चापि विशेषतः तस्मान्नाम्नां सहस्रेण पूजयेद्यो जगद्गुरुं। जपन्नाम्नां सहस्रं च स याति परमां गतिं। श्रेयः कीर्तिर्धीर्धृतिस्तुष्टिः सन्ततिश्च निरामया अणिमा लघिमा प्राप्तिरैश्वर्याद्याश्च सिद्धयः। सर्वभूतसुहृत्वं च लोके वृद्धिः परामतिः भवेत् प्रातश्च मध्याह्नं सायं च जपतो हरेः। नामानि ध्यायतो राम सान्निध्यं च हरेर्भवेत्। अयने विसुवे चैव जपन्त्वा लिख्य पुस्तकं दद्याद् वै यो वैष्णवेभ्यो नष्टबन्धो न जायते। न भवेच्च कुले तस्य कश्चिल्लक्ष्मीविवर्जितः वरदो भार्गवस्तस्य लभते च सतां गतिम्। वरदो भार्गवस्तस्य लभते च सतां गतिम्। श्री अग्निपुराणे दाशरथि राम प्रोक्तं श्री परशुराम सहस्रनाम स्तोत्रं संपूर्णं। श्री भार्गवार्पणमस्तु। श्रीरस्तु। प्रिय भक्तों, यदि वीडियो आपको अच्छा लगा हो तो वीडियो को ज़्यादा से ज़्यादा सब्सक्राइब करें, शेयर करें, लाइक करें, बेल आइकन के बटन को दबाएं। यदि चैनल में नए हैं तो ज़रूर सब्सक्राइब करें। मिलते हैं एक और वीडियो में। जय श्री राम।